گۄڈنیٚتھ مہراز گوٚو کٲم کَرٕنۍ پنٛنہِ پنٛنہِ ریٖتی اَنُسار، یِتھ پٲٹھۍ زَن تۄہہِ پَنٕنۍ ریٖتھ چھِ، کیٛازِ شِوراترٛی چھِ پَنٕنۍ پَنٕنۍ ریٖتھ ہر أکِس اِنسانَس، ہر کُنہِ کۄلَس پنٛنہِ پنٛنہِ حِسابہٕ الگ الگ۔ وۄنۍ چھُ اَتھ منٛز گۄڈنِچ کٲم چھِ آسان کَرٕنۍ، وَٹُک چھُ کھارُن، اَتھ چھِ پاہن بَرٕنۍ۔ کِتھ پٲٹھۍ چھُو تۄہہِ پنٛنہِ ریٖتی اَنُسار یہِ وَٹُک سجاوُن، یہِ وَٹُک چھُ سجاوُن، اَتھ چھِ آرِ تھاونہِ تَلہٕ کَنٮ۪تھ، وُسُر گنٛڈُن، نٲرِوَن گنٛڈُن، ٹیوٚک لاگُن۔ یِم سارے کامہِ کٔرِتھ چھِ کینٛژَن چھِ پنٛنہِ ریٖتی اَنُسار تِم چھِ کرٛوٗل کھاران اَتٮ۪ن وَٹکُر رازَس نِش۔ سُہ کرٛوٗل چھُ کھارُن، بالٹیٖن چھُ اَتٮ۪ن تھاوُن پانَس برونٛٹھ کَنۍ، اَتٮ۪ن چھُ تھالَس منٛز سورُے سامگری یُس زَن اَتہِ وَٹَک مَسالہٕ تہِ اوٚنمُت آسِوٕ، سُہ چھُ اَتھ تھالَس منٛز تھاوُن سورُے کھوٗلِتھ۔ اَتھ منٛز چھُ تیل چھُ آسان، ماچھ چھُ آسان، دُپہٕ چھُ آسان، گٮ۪و چھُ آسان، توٚمبوٗل چھُ آسان، بھگوانَس شرٛان کَرنہٕ خٲطرٕ واریاہ سامگری آسان چھِ، یہِ چھُ سورُے تھاوُن اَتھ تھالَس منٛز، أکِس تھالَس منٛز، مگر کھوٗلِتھ تھاوُن۔ برٛیٚیہِ سَرشَف چھُ آسان، کوفوٗر چھُ آسان۔ تہٕ وَٹُک کھٲلِتھ چھُ سیٚنٛدرِ ٹیوٚک بَناوُن، اوم دۄد چھُ تھاوُن اَتٮ۪ن، زامہٕ دۄد چھُ تھاوُن، رَتَن دیٖپ چھُ تھاوُن تیار کٔرِتھ، یہِ چھُ زالُن، دُپہٕ چھُ زالُن، کھِترٕ پال چھِ تھاوٕنۍ، کَولہِ ہَن جورا یُس زَن اَتٮ۪ن تُہۍ تھاوان چھِو، یہِ وَٹُک ییٚتٮ۪ن تھاوان چھِ، تَتھ دٔچھِنۍ کِنٮ۪تھ چھُ تھاوٕنۍ کَولہِ ہَن زٕ، یِم اَتٮ۪ن کھِترٕ پال وَنان چھِ، یِمن چھِ توٚملہٕ پھٔلۍ ہَن منٛزَس ترٛاوٕنۍ، یِمن چھِ پانرَژِ ہَن منٛزَس ترٛاوٕنۍ، ژوٗنٛٹھ چھُ تھاوُن زٲلِتھ اَمی دٔچھِنۍ کِنتھٕے وَٹکُر رازَس پانَس دٔچھِنۍ سایڈِ تھاوُن چھُ ژوٗنٛٹھ تہِ زٲلِتھ، دُپہٕ زالُن، رٔتِنۍ دِپ زالُن، نارِ تھاوُن بَنٲوِتھ، کۄنٛگہٕ ٹیوٚک تھاوُن بَنٲوِتھ، پوش پھٕژراوٕنۍ، اَرگ سۭتۍ اَتھ اَرگ چھَلُن، توٚملہٕ مَچھَنا چھَلٕنۍ، سۄ ترٛاوُن یِمَن پوشَن سۭتۍ۔ پَتہٕ الگ وُشقہٕ پاو کھنٛڈ آسہِ، اَتھ ترٛاوُن توٚملہٕ ژِرٕ کھنٛڈ سۭتۍ، یہِ چھُ یِکوَٹہٕ چھَلُن۔ پَتہٕ چھٔلِتھ چھُ اَتھ تیل مَچھانا سۭتۍ ترٛاوٕنۍ اَتھ وُشقہٕ توٚملَس، نارجیل ژَٹان کھنٛڈ آسہِ سُہ چھُ کَترٲوِتھ ترٛاوُن اَتھ منٛز، کھٔزٕر چھُ أتھۍ وُشقہٕ توٚملَس منٛز ترٛاوُن، بادام مَچھانا چھِ أتھۍ وُشقہٕ توٚملَس منٛز ترٛاوٕنۍ، پَمبَچھ مَچھانا چھَس ترٛاوٕنۍ، نابد مَچھانا چھَس ترٛاوٕنۍ، کٲنٛٹہٕ گَنٛڈ مَچھانا چھَس ترٛاوٕنۍ۔ یہِ یِکوَٹہٕ رَلٲوِتھ چھُ تھاوُن ٲگن، یُس زَن پَتہٕ اَتھ زالُن چھُ، یہِ تہِ چھُ تھاوُن تیار، یَتھ زَن أسۍ وِہرٲتی چھِ وَنان۔ سیرِ 8 چھِ اَتٮ۪ن تیار تھاونہِ ٲگنہٕ خٲطرٕ، میٚژِ مَچھانا چھِ تھاوٕنۍ اَمہِ ٲگنہٕ خٲطرٕ تیار، کَولہِ ہَن زٕ ژور چھِ تھاونہِ اَتٮ۪ن پانَس نِش تیار، اوم دۄدٕ ہَن، زامہٕ دۄدٕ ہَن، یہِ چھُ تھاوُن تیار۔ اَمہِ پَتہٕ چھِ یِم زَن یِم سٲری چیٖز تیار تھٲے، پَتہٕ چھُ چوٗنہٕ سۭتۍ اَتٮ۪ن ییٚتٮ۪ن یہِ وَٹُک تھوٚومُت آسہِ، اَتھ وَٹکَس کھوورِ سایڈٕ چھُ مطلب پانَس یی یہِ کھوورِ سایڈٕ، وَٹکَس یی دٔچھنہِ سایڈٕ، أتھۍ کوٗنَس پٮ۪ٹھ چھُ بَناوُن یَتھ زَن أسۍ برٛہمہ کَلش وَنان چھِ، کَلشہِ ہَن بَناوٕنۍ۔ اَتھ کَلشَس پٮ۪ٹھ چھِ ڈوٗنۍ أکِس گٔڑوَس منٛز ڈوٗنۍ تھاوان، یُس زَن اَتٮ۪ن پَنُن پَرِوار آسہِ، یِم زَن یہِ کھٮ۪تھ ہٮ۪کَن۔ اَمی وِزِ چھِ پَتہٕ یِم شامَن ییٚلہِ پوٗزا سماپت گژھِ تِم چھِ پَتہٕ کھیٚنۍ۔ تہٕ یِم ڈوٗنۍ چھِ اَتھ گَڑَس منٛز ترٛاوٕنۍ، تھاوُن چھُ اَتھ کَلشَس پٮ۪ٹھ، اَتھ منٛز چھُ ترٛاوُن دربٮ۪ن دۄن تٕجَن چھُ بَناوٕنۍ ویٚشتٕرۍ ہَن، سُہ چھُ اَتھ گَڑَس منٛز تھاوُن ترٛٲوِتھ۔ پَتہٕ چھُ اَتھ برونٛٹھ کَنٮ۪تھ اَتھ کَلشَس برونٛٹھ کَنۍ دٔچھنہِ سایڈٕ پانَس اَتٮ۪ن چھِ کَولہِ ہَن اَکھ تھاوٕنۍ، اَتھ زَن أسۍ پوٗرنادِ پاترٕ وَنان چھِ، اَتھ منٛز چھِ دُکانہِ ویٚشتٕرۍ ہَن تھاوٕنۍ، بیٚیہِ چھَس پانرَژِ ہَن تھاوٕنۍ ترٛٲوِتھ۔ پَتہٕ چھِ کٲم کَرٕنۍ، دُپہٕ، رَتَن دیٖپ، ژوٗنٛگ، یہِ چھُ زالُن۔ ییٚلہِ یہِ زول، اَرگہَن پوشان چھِ پانَس برونٛٹھ کَنۍ تھاوٕنۍ، یونہِ تہِ چھُ تھاوُن اَتنَس تیار ہۄتھ تھالَس منٛز یَتھ منٛز یہِ تۄہہِ یہِ سامگری تھوٚومُت چھُ، یونہِ ہَن تہِ اَتٮ۪ن تھاوٕنۍ تیار۔ وۄنۍ چھِ کٲم کَرٕنۍ، گۄڈنِچ اَتھ کَلشَس چھِ پوشہِ برگہن ترٛاوٕنۍ۔ ترٛٲیِو تُہۍ پوشہِ برگانا برگانا مَرا کَلشَس کُن۔ اوم سوستی شرٛی گणیشاے نمः، ॐ शुक्लं वरदरं विष्णुं शिशुवर्णं चतुर्भुजं प्रसन्नवदनं दहवि सर्वविघ्नोपशान्तये अभिप्रीत्यार्थसिद्ध्य अर्धं पुरतो या सुररपि सर्वविघ्नच्छिदी तस्मै श्रीगणाधिपतये नमः। ओंकारो यस्य क्रमपदजठरं छन्दिविशीर्ण शाखा ऋक्पत्रं सामपुष्पं यजुरजित्फलं स्यादथर्वा प्रतिष्ठा यज्ञेच्छाया सुशीतो द्विजगणमधुपहगीयते यस्य नित्यं शक्तिसन्ध्या त्रिकालं दुरितभयहरोपहतनु वेदवृक्षः स्वच्छाया त्रावण कलशस्पोषवर्गान् वर्गान् मारा सुच्छाया चरधर्ममूलवलया पुण्यालवालहनितो धीविद्या करुणाख्यमादिवलसीदिस्तीर्ण शाखाश्रितः सन्तोषो जलपल्लवा शुचीषा पुष्पा सदा सद्बला सर्वाशा परिपूरका विजयते श्रीवेदकल्पो द्रुमः मूलाधारा उत वः कला मिश्रितं पूर्ववस्व ब्रह्माथानात् परमगहना तत्सवितोर्वरेण्यं भर्गो देवाशजकलमयी धीमहि कुरु धियो यो नाप्यपदममृतं चोदयन्ना परं तदा मुक्ता विद्रुमहेमनीलधवला छायार्मुखा त्रीक्षणात् युक्ताम्यन्दनिबोधरत्नमुक्तां तत्त्वात्मवर्णात्मिकां गायत्रीं वरदाम्बयां कुष्करां शूलं कपालं गुणं शङ्खं चक्रमथारबिन्दुयुगलं हस्तरवृहन्तीं भजे। गायातु वरदा देवी त्रिशिरा ब्रह्मवादिनी गायत्री छन्दसा मातर ब्रह्मयोनि नमोऽस्तुते। आयातु वरदा देवी त्रिशिरा ब्रह्मवादिनी गायत्री छन्दसा मातर ब्रह्मयोनि नमोऽस्तुते। ॐ आयातु वरदा देवी त्रिशिरा ब्रह्मवादिनी गायत्री छन्दसा मातर ब्रह्मयोनि नमोऽस्तुते। ओमोऽस्य गायत्री वहनमोष सोऽस्य बलमस्य प्रारुषति वनदहमनामस्य विश्वामस्य विश्वा सर्वहमस्य सर्वराभ्य बों बों बुवां सामहं जनां तपं तस्य वितुर्वरिणं भर्गोहदय धीमहि धियो यो नः प्रचोदं भद्रं पश्येम प्रचरेमे भद्रं भद्रं वदेम शृणुयाम भद्रं तन्नो मित्रावरुण महमान्तमदेति छन्दो पृथ्वी वद अभिनो देवी कलशसि मरा पोषण पोषण त्रावण सिर्फ कलशस पोष त्रावण अभिनो देवीरवासा महाशर्मना पत्नी अचाना पत्रा सजा हेन्द्राणीं वप हविवरुणानं वरुणानीं स्वस्तये अग्नेयं सोमापीत महीदा पृथिवी जन इमं यज्ञमिमिषतां विभ्रातां नवरिमभि तोयोराकृतवपयो विप्ररेहन्देतभि गन्धर्वस्य ध्रुवे पदे शोनः पृथिवी भव अनुरखेनानि वेशिनि यक्षेण शर्मा सबरा अतो देवावनतो न यतो विष्णवे जगरमे प्रतिभा सप्तादामा इदं विष्णवे जगरमे त्रिधानि दधि पदं समूढम शेपां स त्रीणि पदा विचक्रमे विष्णु गोपा अद्दापि अतो धर्माणि धार्य विष्णु कर्माणि पश्यन्त यतो व्रतानि पस्पृश इन्द्रस्य युजे सगातात् विष्णु परमं पदं सदा पश्यन्त सूर्य देवो चक्षुरात्म तद्व प्रासुप्नु जागृवांसा समिन्ते विष्णुर्यत् परमम्। ॐ गायत्रे नमः भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात्। ॐ गायत्रे नमः भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ गायत्रे नमः भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। मरा गई तोमुल फुल्याना युस जन अर्घ पोषण सत तोमुल त्रोमुत छु साइडस कुन अमि मज गई तोमुल मछाना तुन अर्घ मछाना सह गो यम जन होतन वत च्वांगिस यम साइड तम कावले ज थामच यथ जन खेत्रपाल वन यमन गई तोमुल फलहना फलहना मंजस त्रावन यम यो अर्गो मारा ओम त्रावन फलना फलना मारा यमन कुन ओम दृष्टे नमः उपादृष्टे नमो अन्नदृष्टे नमः क्षात्रे उपाख्यात्रे नमो अन्नक्षात्रे नमः शण्वते नमः उपाशण्वते नमः सत्ये नमो असत्ये नमो जाताय नमः जाताय नमो जनिष्मानाय नमो भूताय नमो भविष्यते नमः भविष्यते नमः चक्षे नमः श्रोत्राय नमो मनसे नमो वाचे नमो ब्राह्मणे नमः शांताय नमः तपसे नमः भूतं भव्यं भव्यं वषट् स्वाहा नमः रक्षं यजुर्वषट् स्वाहा नमो गायत्री त्रिष्टुप् जगति वषट् स्वाहा नमः पृथ्वी अंतरखं दुर्वषट् स्वाहा नमो अन्नं कृषिर्वषट् स्वाहा पिता पुत्र पौत्र वषट् स्वाहा नमः प्राणो व्यानो अपानो वषट् स्वाहा नमः भूर्भुवः सर्षट् स्वाहा नमः त्रय मारा वंगो त्रावुन बे कलशस पोष बरगान बरगान ओम य विश्वात चोर्वता विश्वात मुख विश्वात हस्तावता विश्वात संभाव्यादमते संपित्र दावा पृथ्वी धन्यन देवाय ओम आ ब्रह्मण ब्रह्मावर्त श्रीजाय तामस्मे राष्ट्रे राजन्य शिवेश्वर महारथो जय दुग्धृतेनुड्डा अन्नोडानाशो सप्तृष्णोरथे पुरेन्द्रयोषा सभयो युवावसि यजमानस्य वीरो जयतां निकामि निकामिना पर्जन्यो वर्षत् फलवतीर्णाम् औषधयां पठतां योगाक्षेमो न कर्व्यताम् ईशेतर्जेता वाय वासुपाय वासुदेव। दिवा सविता प्रभृत श्रीशतमया कर्मणे आप्यायमदग्नदिव प्रजापतिरन्नमिव यक्ष्मवाजिना ईशतमकाशंस परिभोरुद्रशेषद्रवृण्वतो ध्रुवा अस्मिन् गोपात् शतापर्हि यजमानस्य पशूनापहि यजमानस्य पशुपात् दिवसदा सवितो प्रसुष्णर्भोभ्यां पूष्णहस्ताभ्यामात् कुशदशे प्रतिशमरक्षा प्रतिशाराजि प्रियमागाद्विष्णा परिरसा मनुना कृता सुधिया विदिश वर्वन्तरिक्षं विहीन्द्रस्य परिषुतमसि माधो मोपरि पुरोस्तारिधिया समाचिता तिमारिषदिवर्बर्हि शतवर्षं विरोहसहस्रवर्ष विवयं रोहिमादितारस्नासेन्द्रियाणि सननं पूषाति ग्रन्थिं ग्रन्थात् वसते मासेन्द्र त्वा बाहुभ्यां वदसि बृहस्पति मृदनाधरामि देवा अङ्गाम तदा हरन्ति कवया पुरस्तादेभ्यो दशमिह बर्हिरास वसो पवित्रमसि शदारमुसुना पवित्रमसि सहस्रधारमायुष्माव प्रजा संसदामि राजपोषेण बहुला भवन् मधु मद्ग्रथवद्विनवामाना जीवा जीवन्ति रूपा वासुदेव माता ऋषानो कर्म द्योरसि पृथिव्यासि विश्वदाय परिणदमनाहृतासि महवास विश्वा स विश्व्याचा स विश्वदाय वतस्तोको हतो द्रवसो अग्नि बृहतीनाकाय स्व द्यावा पृथिव्या सम्पृजतामृतावरि वर्मिणा मधुमस्त्रा महेन्द्रः दानस्य धातया इन्द्रस्य भागा सोमेन सोमेन हताजतमसि विष्णु विष्णु हयं रखे स पूजाग्र महीत्रनाम महीत्रनाम अवस्तोधमनमित्रार्यमना दूरदर्शन वरणसि न हि तेषामाचरण हत सुवारण्य ईशेरि पोरगाशंसु यस्मा पुत्रासु आदित्य प्रजावस् मृत्याय ज्योति मे ज्योतिर्जस्नं सोर्मण सोमानं स्वर्णं कृणो ब्रह्म कक्षेन यौषधियोरवाणि अमीवः वसो व्युत्पुष्टि वर्धना सोना सुजुताय महाराशंसारोरस दुरिति प्राणामर्षे रक्षा हनुम ब्राह्मणस्पतिः। वह मरा गो तुम कर छना तुल यह जन कलशस ब्रो कन कावल हन थोमुत यथ मज दुकान वेस्टुर आज गई टेकर छना त्रावन बे गोस पोश बुर्ग अथ कावल मन त्रे लट त्रावन अत पान रछान मज कावल थवन पे त्रावन वन वेस्टुर छुस मंजस मंजस टेकर छना त्रावन बे पोश बुर्ग हन त्रावन त्रे लट तो अमे वेस्टुर सत भगवानस कलश भगवानस कुन लवहन दिन। ओम संवत्सरजां हृदयं संसृष्टं मनो अस्तु वा संसृष्टा तन्वा सन्तु वा संसृष्टा प्राणो अस्तु वा संप्रिया वा प्रियास्तन वा संप्रिया हृदयानि वा आत्मा वा स्वसंप्रिया संप्रिया तनु मम दिवं लवेन मन कलश भगवान स्मन अग्निरायोरस्य दशेते मनुषा आयुष्कृत ते अस्मा अमुष्मा आयुर्दे इन्द्रस्य प्राणसिद्धि प्राणं ददातु यस्य प्राण तस्मै ते स्वाहा। दिवं लवेन कलश भगवान स्मन पितॄणां प्राणसिद्धि प्राणं ददातु येषां प्राणस्य विवासा मरुदा प्राणसिद्धि प्राणं ददात् येषां प्राणाचेभ्यो वासा विशेषे दिवाना प्राणसिद्धि प्राणं ददात् येषां प्राणाचेभ्यो वासा प्रजापति परमेश्वरा प्राणसिद्धि प्राणं ददामि यं प्राणसेभ्यो वास यदः सर्पति सर्वराभवय नमस्तं नितम् अपवकृता कृतस्य धारामृतस्य बन्धामित्रेण ददं प्रयतं मरुद्भीता विष्णोपषद् कविरान् पामानस्तोमिना गायत्रावर्तना पां शिबिरेण द्वारां बृहतारथन्त्रेण तृष्टुभावर्तना शुक्रस्य वीर्यासृजमसो अग्निसां महत्रे जगता वर्तना दिवसा सवितानयन्तो जीवात जीवानशा सदेवा आयुष्मन्त सेनामृतेन आयुष्यमन्त तेषाम् आयुष आयुष्मानमस ब्रह्म आयुष्यमत ब्रह्मण आयुष्यमान आयुष्मानमस अग्निर आयुष्मानस वनस्पतिर्भि आयुष्यमान समत समाज यज्ञ आयुष्मानस दक्षिणाभिरायुष्यमान समत समायुष्मत सोम आयुष्मानस औषधिभि आयुष्मति स आयुष्मानमत औषध आयुष्मति स वद्भिद आयुष्यमति समत समाज इमम अग्नायुष्य वर्धसि कृति धर्म दिवन कालशस कुन लव्याना कृति धर्म मोज वरुण संशिषति मातेव आदित्य शर्मा यक्षे विषदि वा जरादिषु यथा श्रेणो प्राण सौते प्राणं दतां तेन जीवा यत्रा वर्णयो प्राण सौते प्राणं दतां तेन जीवा बृहस्पति प्राण सति प्राणं ददात तेन जीवा। वह महाराज गो युस जन हु वुष्कत तोमुल इकवट छोलमुत यथ जन नारजील खजर इत्यादि तेल वेल त्रोय सतन त्रोमुत अम कम फलहना तुल यथ कलशस पूर साइड त्रावन यह फलहन वुष्कत तोमुल। ओम यदि वा पुरोसादो अग्निनेत्रारख्यो हनसेना पातु तेना अवन्तु तेभ्यः स्वाहा। वह गई मारा बे फलहना तुल यह गो अत कलशस दक्षिण साइड त्रावन बे फलहना। यदि वा दक्षिणा सुयमा नेत्रारख्यो हनसेना पातु तेना अवन्तु तेभ्यः स्वाहा। वह गई बे वुष्क तोमुल फलहना तुल गो अत कलशस पश्चिम साइड त्रावन। यदि वा पश्चात् सुमरो नेत्रारख्यो हनसेना पातु तेना अवन्तु तेभ्यः स्वाहा। वह गई बे वुष्क तोमुल फलहना तुल यह गो अथ कलशस खोर साइड त्रावन। यदि वा उत्तर असाधु मित्र बरो नेत्रारख्यो हनसेना पातु तेना अवन्तु तेभ्यः स्वाहा। यदि वा ऊपर वह मारा गो बे वुष्क तोमुल फलहन तुल यह गो अत कलश चित्र युस बनो अत मंजस त्रावन फलहना। यदि वा उपरिषद सुमनेत्रा वसदन्तो रक्षो हनसेना पातु तेना अवन्तु तेभ्यः स्वाहा। وۄنۍ گوٚو بیٚیہِ یِہوے وُشکہٕ توٚمُل پھٔلۍ ہنا تُلٕنۍ، یہِ مہرا گوٚو اَتھ کَلشَس پوٗرٕ سایڈٕ ترٛووٕ اَتھ پوٗرَس تہٕ دَکھنَس منٛزَس یُس حِصہٕ چھُ أتنَسٕے ترٛاوٕنۍ یہِ بیٚیہِ پھٔلۍ ہن۔ اہم سندا رکھیا سندگدم رکھیوگنی پوٗرا سدی رکھیوگنی سوہا۔ وۄنۍ مہرا گوٚو یُس زَن دَکھنَس تہٕ پَشچِمَس منٛزَس جاے خٲلی چھِ اَتٮ۪ن ترٛاوٕنۍ بیٚیہِ وُشکہٕ توٚملہٕ پھٔلۍ ہن۔ اوم یمایا دکھینا سدی رکھیوگنی سوہا۔ وایوی۔ وۄنۍ مہرا گوٚو یُس زَن پَشچِمَس تہٕ وۄترَس منٛزَس جاے خٲلی چھِ اَتٮ۪ن یہِ وُشکہٕ توٚملہٕ پھٔلۍ ہن ترٛاوٕنۍ اَتٮ۪ن تہِ پَتھر۔ اوم مرد بہ پچا سدا رکھیو ہبیام سوہا۔ بیٚیہِ وُشکہٕ پھٔلۍ ہنا توٚملہٕ پھٔلۍ ہن تُلُن یِکوَٹہٕ رَلٲوِتھ یُس زَن چھُ یہِ تُلُن، یہِ گوٚو وۄنۍ یُس زَن وۄترَس تہٕ پوٗروَس منٛزَس جاے خٲلی چھِ اَتٮ۪ن ترٛاوٕنۍ یہِ وُشکہٕ توٚملہٕ پھٔلۍ ہن۔ مِترا وَرُنابیام وتارا وتسادابیام رکھیو ہبیام سوہا۔ وۄنۍ مہرا گوٚو أتھۍ یُس زَن یہِ کَلُس چھُ اَتھ منٛزَس یُس زَن تۄہہِ وُشکہٕ توٚملہٕ پھٔلۍ ہن ترٛٲوٕ اَتھ ہیٚرٕ کَنٮ۪تھ بیٚیہِ وُشکہٕ توٚملہٕ پھٔلۍ ہن ترٛاوٕنۍ۔ سوم وپارِشدتی وسودتی رکھیوگنی سوہا۔ وۄنۍ مہرا گوٚو یُس زَن اَتھ کَلشَس برونٛٹھ کَنہِ کَولہِ ہن ٲس اَمِچ یہِ پاہن یہِ ترٛاوٕنۍ نیرمالَس منٛز، ترٛاوٕنۍ اَتھ کَولہِ منٛز نٔو پان رَچھ ہنا بیٚیہِ۔ یُس یہِ نوٚو پون چھُ یُس اَتھ منٛز یہِ ویشتُر چھُ اَمہِ سۭتۍ چھِ پانَس کُن دِنۍ لَوِ ہن لَوِ ہن۔ اوم आपो हिषामयो भवथना वृजे ददातना महिरनाय च खेजे यो वा शिव तमोरास तस्य भजयते हनामुषितिर्विमातर तस्मामारंग मम वो यस्य खियाय जनवत् आपो जनयथा जना। یُس زَن مہرا اَتٮ۪ن تۄہہِ یہِ وُشکہٕ توٚمُل یُس زَن تھوٚمُت چھُو اَتھ کُن دِنۍ اَمہِ کَولہِ منٛز پان لَوِ ہنا اَتھ وُشکہٕ توٚملَس کُن۔ اوم ہپیاسے سمیدوتے وِشیت سُماورشینا بوا واڈشے سنگت۔ وۄنۍ گٔے بیٚیہِ تُلٕنۍ اَمی ویشرِ سۭتۍ لَوِ ہنا دِنۍ یِم زَن پوش تۄہہِ اَتٮ۪ن چھِو یِمن کُن لَوِ ہنا دِنۍ۔ اوم پُشپاوتی پرسومتی پھلی پھلاوتا اشواے واسا ویرودا پارایشنا۔ وۄنۍ مہرا گوٚو یُس زَن ٹیوٚک بَنومُت چھُو اَتھ ٹیٚکِس کُنَتھ دِنۍ پان لَوِ ہنا۔ گندھدہرم دوٗرادرشم نِتیہ پُشٹاکریشنمیश्ورم سروابھوٗتاناتامیو پاہویش۔ درب یتھ زَن اَتٮ۪ن پانَس برونٛٹھ کَنۍ تھٲومٕژ چھو اَتھ کُن تہِ دِنۍ پان لَوِ ہنا اَمی کَولہِ منٛز۔ دربے کرمینے ونسپتِمشی پرتِشم رکھیا پرتِشاراتی پرٛیم آگاد وِشنا پریرسم مرونا کردا سُدیا وِتِشٹھ ورونت رکھیم وِہی دوٗرسی۔ وۄنۍ مہرا گوٚو اَمی منٛزٕ پان لَوِ ہنا دِنۍ اَمی کَولہِ منٛزٕ دُپہٕ یُس زَن زٲلِتھ چھُ اَتھ کُن پان لَوِ ہنا اَمی منٛز۔ دوٗرسے دُروا دُرونتم یو اسمن دُروتی تم دُرویا ویا دُروا अस्मातुम च ध्रुव देवान हमास वह्नि तमम सस्नि तमम पवरे तमम इष्ट तमम देवो हो तमम विष्णु क्रमोषि आहुर्दमसि हवृदानं दहम समहन मित्र। दिवन अथ कुन लवि हला लवि हला सुई मंत्र दुपस कुन पान लवि हला लवि हला चक्षा परीक्षा वरुदा वातया वस्वता दुभ्यन्तो गायत्ने छन्दसा अंगिरसा रुद्रसा दुभ्यन्तो दृष्टिबिना छन्दसा अंगिरसा आदितसा दुभ्यन्तो जागतिना छन्दसा अंगिरसा विषयता देव वशान दोपयन्तो अनुषबिना छन्दसा इंद्रसा दुभ्यन्तो वर्णसा दुभ्यन्तो विष्णुसा दोपयन्तो। वै मारा गो रतन تہِ یُس زَن ژونٛگ ہُہ دَزان چھُ ہوٚتٮ۪ن تَتھ کُن یہِ لَوِ ہنا پان لَوِ ہنا۔ ودیم تمسس پری جوتِش پشنتا وتنم دیوم دیوتر سوریا اگرما جوتِروتمم۔ وۄنۍ مہرا گوٚو رتن دیٖپس کُن اَمی کَولہِ منٛز دِنۍ پان لَوِ ہنا۔ تیجو شے شُکرمشے جوترسداماشے پرٛیم دیوانم انادृष्टم دیواجنم دیواتابھیستو دیواتابھیو گرہنامی یجبھیستو یجبھیو گرہنامی۔ وۄنۍ مہرا لٲگۍ تو یُس زَن ٹیوٚک بَنومُت چھُ اَمہِ لَگہِ پانَس کَمٕے رَژھِ ہنا۔ سۄللاٹی تِلکم अध्वर्युयं यज्ञ असो देवा औषधि पशुमि वेदनाय विश्वस्मा पोता ध्रुवा अस्तु देवासा पेनवासा घृत वदेव। तुलन मारा अथस पान छना त्रावन अम पत तुलन अर्घ फलना पोश वर्गाना ये मुश्कान है थाउन कालस। ओम यह वदे महापाजष्ठ पर्वता एव विजय चलेत विवाह एव विजय चलत इंद्र इवि हे ध्रुवा तेषां यज्ञं वदर। वह मारा गो पानस खोरन तल त्रावनि दर्बे जहन इमाम इंद्र अदे दर ध्रुवम ध्रुवम द्रवीना हविषा तस्मा सोम अदे ब्रुवा तस्मा वो ब्रह्मानस्पत। वह मारा गो कलशस ब्रोंठ कन त्रावनि ज दर्बे तुज ध्रुव ध्रुवा पृथ्वी इतने पृथ्वी माता पे कलशस अतन पृथ्वी कलशस ब्रोंठ कन जन जमीन अत पे त्रावनि दर्बे तुज ज ध्रुवा ध्रुवा पृथ्वी ध्रुवा सा पर्वता मे ध्रुवम विश्वमेदम जगत ध्रुवो राजा विशामसि। वह गो अथस पान छना त्रावनि वह गो अथ यतिन दरब त्रव अत पे गई लागनि अत दरबे पे गो टेकरे छना लागनि। महीदा पृथ्वी चना यमम यज्ञ मिमिक्षाता अपराधहनो बरीमबि पोशाना च त्रयो अत पे कन वन त्रयो आकाशस कुन टेकरे छना बरी तथा पर्वतानां क्षेत्रं व्यप्रशि पृथ्वी प्रया भूम्य पर्वतते महाराजन महीने निषे घनप। युस जन कलश छु। وۄنۍ گٔے کاشس کُنتھٕے پوش برگہن تراوٕنۍ۔ گنپتی گنیشتا ہوتا وپرتم کبینا کنچا مہامرکم مگمن چترمرچ کُمار ماتا سمبوتم گوہا پیپرتی نہ دادی پترے انیکم میری جان پورا پشنتنے ہوتا مہورتا وش پوروارتمچینادا پرمود श्रियं देवी वप हवि श्रीमां देवी जोज इयं शिष्मे पिर्वे सकाय वा रुजा सानो गिरिनाथ विषभिरुर्मवि पारावातग्निमवाशि सौरक्तभि सरस्वती मा विवासी मादितभिः समेत हिरण्य प्रकार हरदं जलन्ति द्रपहतं दर्पयन्ति पद्मजेतः पद्मावरणं तमेव हवे श्रेया विश्वकर्म विश्वदेव विश्वदिदादर्श तीर्थाग्रत छदाराय सृजाय संवासुज ब्रह्मदेवानां पदवी कवीनां ऋषिव प्राणामय सम्रगाणां श्रीनगद्र सुदी तिरुवण्णानां सोम पवित्रमेतद्रेव प्रतद्विष्णुतवति वीर्याणां रघुहन भीमकुचोरगिरि यशोरुषतृषविक्रमणेषदिक्यान्ति भुवनानि विश्वा यो रुद्राघ्नव यो अप्सयोषदिषय वनस्पत् यो रुद्र विश्वभुवन विवेशे तस्मा रुद्र नमो अस्तु देव अग्निमीरे पुरोहितं यज्ञस्य देवमृत मुहूर्तामृतनादात ईशितर्जेता वा एव स्वपय वा स्वदेवा वा सव्यत् प्राप्रयतो षडतमया कर्मण्ये अग्नाय शिवेत यग्रणानो हव्यदात निहुचादे बरे षण्णो देवीरभिषये हपो भवन्तो वितयेषं योरभिषव त्रावण पोष बर्गहन कलशस कुन्थे अहं पितराणां सविदात् आवेशना पचा भापातं च विक्रमहनं जाव्य बर्हि सदया सदया सुतय च बडन्त पिता च यः गमे वोषते विष्णवासाकरणमे धर्मे जुषे विषय वर्धन्तो दासजतो योग्यरोहमेयं पादो सदेवे सदा फाल्गुने शक्त्या चक्रिणी क्रिया सा गोविन्दा दुर्गा त्र्यम्बका वर्णा जगणबर अग्नि शान्ता दिव्या पितृगण आत्मा रात्रि प्रपदि जननी सर्वभूता निवेशिनीं भद्रहं भगवतीं कृष्णा विश्वस्य जगतो निशां संवेशिनीं संयमनीं ग्रह नक्षत्रमालिनीं प्रपन्नोऽहं शिवां रात्रि भद्रे परं पारमशिमहे नमः। कालरात्रे नमः रात्रे नमः अग्रनाथ शिवरात्रे नमः। यो रुद्र विश्व भवन यो रुद्र विश्व भवना विवेशे तस्मै रुद्र नमो आसुदेवः नमो आसुदेव। ओम मंगे तुरंत तमल फलहना यह गो त्रावन मन क्षेत्र पालन बे ओम क्षेत्र से पद कावलन दर कावले चोन किस नश तिम गई क्षेत्र पाल तिम त्रावन बे तमल फलहना क्षेत्र से पदेन वयमिते निवेजयामसि कामशं पोषयत सनाम रडाते पूर्वी देवी पत्र वडगण हाथाय अग्नि बलेभ्य दक्षिण अग्नि वेतारा नंदति बहु घात केशर पश्चिम स्थान क्षेत्र पालाय वाभि मंगलरा उत्तरी योगनि बलेभ्य ईशान विषसेना वद्रे जयसेना पाताली तेजाय महति झंडाय समस शिवरात्रि हजदव्य तथ विष्णु परम तद्व पराशुगपन जाग्रवांसा समिते विष्णुर्यत् परमं पदं विष्णु पंचातन देवताभ्य अभ्यंकरे देवी नमः क्षमंकरे भव क्षमंकरे भगवते नमः सर्वशतघात निर्मय हराश देव अमुक भैरवाय नमः कलशस्पोषणाय थपन्मराय यौतेशानो यमारक्षेत चतुरक्ष पतिरक्षण जगताभ्यामिनि परिधिः राजाना सति चास्मानमे वञ्चिते यत्र वेतद् वनस्पति देवानं गुहानामने तत्र हव्यानि गन्तव्यं वञ्चामि हविष जीवनाय काम अज्ञातं वत राक्षिष्मग्राहि जग्राहि यदि वैतदेन तेन तस्याग्ने इन्द्राणि प्रमुक्तमीर्माङ्गादङ्गा लोमनो लोमनो जहादं पर्वाणि पर्वाणि यक्ष्मं सर्वा अस्मादं इदं विवराहामिति तत् विष्णु परम तद्वप्रहासुगुण जाग्रवांसा समिते विष्णुर्यत् परमहं पदं गायत्रे नमः भव स तत्सवितुर्वर भर्गो देवस्य धीमहि धियो प्रचोदयात् ओं गायत्रे नमः भव तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो प्रचोदयात् ओं गायत्रे नमः भव तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो प्रचोदयात् इन्द्रागणं वरमं भुरं यत्वग्रं नाते विद विषेदिवा नाते विदन्ति शूरतनत्रयन्तां तन्वा सर्वतो महादान जलाम अपगच्छम वाङ्गमृग नाबद्रचना तुलि नाबद्रचना नार्जल पीथना सथवं कलश भगवान ब्रोंठ कन नवीद साव करियो यथा प्रचना जाम दद्रचना लय सावित्राणे सावित्र सेतु सदा साधु भस्म पोषणात्म आदित्य महागणपति कुमार श्री सरस्वती लक्ष्मी विश्वकर्मण्य द्वारजा प्रजापति ब्राह्मणे कलशम ब्रह्मचातुर्वेदेश्वर सानुज रघुपति नरभस्म फाल्गुनी शक्त्या चक्रिणी क्रिया सा गोविंदा दुर्गा त्रुमका वर्णा यज्ञ पुरुषा अग्नि शांता दिव्य पितृगण जातदा काल रात्रे ताल रात्रे राहंग रात्रे शिवरात्रे पूर्वी देव पुत्र वडकनाथ अग्नि बोत बल्लेभ्यो दक्षिणे अग्नि वेतारा धनते बहुघात केशर पश्चिम स्थान क्षेत्रपाल वायवी मग्न राजा वत्रे योग्न बल्लेभ्य ईशान विशसेन वरदेवी जयसेना पाताले ते पाताले तेजाय मदी चंडाय समस्त शिवरात्रि यह जदा विष्णु पंचायतन यह विष्णु पंचायतन देवता अभ्यंकरी देवी क्षमंकरी भवान सर्वस्त्रगात्मि यह राशदपति अमुक भैरवाय तंडल तिलतुंडल मात्रम दधिम दधिम मदमिश्रम ओम नमो नवीद नवीद नमः त्रय तमार थब्याना त्याल त्रय तवं कलशस कुन पे पोषण ओम हिरण्यगर्भा समवर्तत अग्रे भूत त्रावण बरगहना बरगना कलशस कुन हिरण्यगर्भा समवर्तत अग्रे भूत से जाता पतिरेका आसीत् स दाधारा पृथ्वी हमते मा कस्मै देवा हविषा विधेम माया प्रहणातो निमिष तथा राजा पतिर्विष जगतो भव ईशयो आसीत् पद चतुर्पद कस्म। तस्मा देवा हवेशा वेदेमाना यावोचादा बल्लादा यश वेषा उपासते प्रशेषं यच्छेत् देवा यश छायामृतं यशमृतो कस्मै देवाय हवेशा वेदेमाना येन हजवग्रा पृथिव्यदृढायन सतं वेदं येनानाकं यो अन्तरिक्षं विमामे वरीया कस्मै देवाय हवेशा वेदेमाना यो इमे देवा पृथिव्यदस्थाने आदरेव दशरे जामान यस्मिन् नानते व्यत्तदा सुरायते कस्मै देवाय हवेशा वेदे यशे मे विशे गिरेय महेता समुद्रं यश रसाय स दिशो यश प्रदेश पंचदेवे कस्मै देवाय हवेशा वेदेमा आपोहयन् महते विषमाय गर्भं ददाना जन्नायं च राग्नं ततो देवाना निर्वते असुरेका कस्मै देवाय हवेशा वेदेमान अना प्रजा ढनयत प्रजापति तदा तदातो सुमान सेमान संवासाना रतो विसकर्ण पहनामय पशुं पशुपतिदात् अर्चन्त सा हवामय अर्चता समिति में अग्नि अर्चता वति अर्चता प्रार्थ प्रेम इदासो अर्चत अर्चन्त पुत्रकावत पुरम न दर्शनम हरचत हरचत हरचत। वह मारा गई कलश पूजा समाप्त। वन तह ब्रोंठ कन थवन पानस चिलमची अख बोड़ पहन थो मंजस गिलास हना अत मं थो पून भरित या गड़ तथ थो पे कन कह बान हना कह कवल हना या प्लेट हना अत पे थोन वन तुम सनु पतुन यथ जन पूजा तुम करान कह पार्थेश्वर बनावन मेच हूं कह सनु पतुल थवन कह पन्ने पन्ने रीति अनुसार यथ तुम पूजा करान सह थवन अथ पे अथ चिलमची मन कुन पे पे कम कर जंग खतर तोमल मछान अतन थवन तथ नून हन पे कन थवन तो गोडनिच कम महरा कर वथुन अकिस कन आय टिकर हना कर तमिस दार वन बंद हन गंड तो सह यी अमिस वन जंग तो योन मुचराउन यह छलुन अत त्रे लट मंत्रान पर ओम गायत्रे नमः अम्बोर्भवस्व तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। अम्बोर्भवस्व तत्सवितुर्वरेण्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम सरस्वती नमः अम्बोर्भवस्व तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात्। त्रय महारावंत पानस यजमानस त्राउन योन्हन ओम यज्ञः पवेतमः परमः रमा प्रजापतिर्यत् सहजमः पुरातात् आयाशमगरः प्रतिमां च शुभरः यज्ञः पवेतमः बलमसतु तेजः। लागु सजंग तत्र महाराज योन्हन यज्ञ प्रोन योन कड़ुन नबर ओम यज्ञ पवेदमस्य यज्ञस्य उपवीतेन उपनयः मे रट मारा अर्घ फलना अथस मज वन भगवानस पे रटो अथ तो अतन थो ब्याख कवलहन या गिलासन अथ मज त्रो वन तो विष्टिन बनवित बे अत गिलासस मन या खोस आस या कवल आस यह रटो खोरस अथस मन दशनस अथस मन रटो तोमल फलहन भगवानस पे रटो अथ यह जन अतन सोनु पतल अथ पे रटो अथान त्रो अथस पे पान रचन रचन। ओम अशे श्री आसन शोधन मंत्र से मेरो प्रश्न ऋषि स्वतलम छंदा कुर्मो देवता आसन शोधन विनियोग रटो अथस मन पान वछाना दशनस अथस मन देव अतन पृथ्वी माता पे पान लवहन थे तुम्हारा कवलहन पत्थर थो दशवय अथ कलस पे मेरो पृष्ठे ऋषि नमा शिरसे दशवय अथ कलस पे सुतलम छंदस्य नमा मुखी असस निश दशवय कुर्मो देवताय नमा हृदय हृदयस निश मारा दशवय अथ आसन शोधन विनियोग नमा सर्व अंगेषु कल पे दक्षिण अथान फिर वह मारा गई दरबे जहान अथस मज रटने यम गई त्रावने अतन पृथ्वी माता पे ध्रुवा ध्रुवा पृथ्वी ध्रुवा सा पर्वता मे ध्रुव विषमेदम जगत ध्रुवो राजा विषामसि। वह मारा गई टेकर छना चंद्र टेकर छना तुल यह गई अतन पृथ्वी माता लागन प्रियम पृथ्वी आधार शक्ति समार्पणम गंधो नमः अथस मार छना त्रावन त्रावन पृथ्वी माता पे अर्घहन पोषण प्रियम पृथ्वी आधार शक्ति अर्घ नमः पुष्पम नमः नमस्कार मारा करे पृथ्वी माता कौन पृथ्वी हाद्रता लोका देवी तम विश्वनाथ तम च हरिमाम देवी पवित्रम करो चासनम। वह मारा गो यम जन अगर दरब तह अतन यह गो यम जन अनामिका दशव अंग यमन गई दरब तह हन थवन मंज तो रोज नमस्कार हन भगवान सुन ध्यान हन करन। ओम शुक्लम वरदरम विष्णुम शशिवर्णम चतुर्भुजं प्रसन्नवदनम ध्यायेत् सर्वविघ्नः पशातये अभिप्रेतार्थसिद्ध्यर्थं पूजितो यः सुरः। सर्व विघ्न छिदे तस्मै श्री गणाधिपतये नमः। बिभ्र दक्षिण हस्त पद्मयुगले दन्ताक्षि श्रोत्रेषुभिः वामे मोदक पूर्ण पात्र परशु नागोपवीति त्रिधा श्रीमान सिंह योगासना श्रुतियोगे शङ्खावहिन मौलिमान् दिशाद् ईश्वर पुत्र एष भगवान् लम्बोदरः शर्मणः सुमुख च गदन्त च कपिलो गजकर्णकः लम्बोदर च विकटः विघ्नराजो विनायकः धूम्रकेतुर्गणाध्यक्ष बालचन्द्रो गजाननः द्वादशैतानि नामानि गणेशस्य समाहुतः या पठेत् शिवोक्तानि सा लभे सिद्धमुत्तमा विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नतस्य न जायते महाबले महासहे महाभय विनाशिनी त्राहि मां दिव्यदुष्प्रेक्षे शतरहनां बह्वरदिन् कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारं सदारमन्तं हृदयाहारविन्दे भवहं भवानि सहितां नमामि। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुः साक्षान् महेश्वरः गुरुरेव जगत् सर्वं तस्मै श्री गुरवे नमः। अखण्ड मण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। श्री गुरवे नमः, परम गुरवे नमः, परमेष्णि गुरवे नमः, परम महाचार्य नमः, आदिशिभ्यो नमः। वह महाराज गो न्यासान करें न्यास करन गो तूनिस निश थवन पन दशवै जात ओम हना बोर हदे निश मारा बे थवन और हदे मोशर से कलस पर मारा बो बो बहादे खरन थबरे छना बुआ हदे हदे मारा थबरे छना धर्म अथोसि स्वाशर से बे मारा कलस पर अम्बो रंग शिब्या त्रिजिनी त्रिजिनी अंग तन्यट यम रलावन यकवाट हम मान हमबो अंग शिब्या हम नमः हमबो अंग शिब्या हम नमः बुआ सतरिनी में हम नमः रोज नमस्कार हम तो भगवान सुन कर बासरिनी में हनुमान रोज नमस्कार करते रोज सर्मद माभ्य हनुमा महारामिका हनुमा जना गणेशकाभ्याम तपासदम करतल कर्पेशाभ्य हनुमा बहुपादयो बहुजान्वो स्वागुह्यो महानाभो जनारदे दबा कंठे सदम शरद पूर्हृदयाय नमः बुआ शरसे सा स्वाशिका वशन महाकवचाय हूँ जना नेत्राभ्यं दबा सदम स्रवता सुतरांग शिभ्याम वरेणम त्रिनेभ्य हनुमा भर्गो देवस्य मदमाभ्यां मदीमनामिकाभ्यां मदीना गणेशकाभ्यां प्रचोदयात् करतल कर्पेशाभ्यां मातात्पादयो सवितरो जानव वरणमकट्टं भर्गो नाभो देव शरद देवमहे कंठे देवनास्कं या चक्षुषे नालराटे प्रचोदाश ओम तत्सवितुर हृदयाय नमः वरेण्यं शिरसे स्वाहा भर्गो देव शिखावन देवमहे कवचाहं देवना नेत्राभ्यं प्रचोदयात् आपहतनयो ज्योते नेत्रयोरसमुखे अमृतं राटि ब्रह्मोर्वासनं शरद ओम यो रुद्र अग्नौ हृदयाय नमः यो अप्सयोषिदिषु शिरसे स्वाहा यो वनस्पतिषु शिखावषड् यो रुद्र विष्णुभुवना विभीष कवच तस्मै रुद्राय नेत्राभ्यं नमो अस्तु अपसार्मदेवा अस्त्राय फलजाताशकं वेदसर्वसर्वां करणं समोनास राजेक्षेत्रिणे धन्तिषदहदेतान्वेदजीवान् सागरेण हवापर्षद्र अद्यतन्य दोहरा कोग्य विश्वप्रश्नावनसन ते सर्वाङ्गेश अपस यह गो न्यासान मारा यमिस न्यास तगन आसि सु कर यमिस न वह तगन आसि तमस गो नमस्कार कड़ित रोजुन वह मारा गई तेल फलना तुलन यह गई छकन फेक्यो दायर पे दिन पथ कुन दरित अपसर्पन्तु भूता ये भूता बहु समस्थिता ये भूता व्यग्न करतहरासे नश्यन्ते शिवः अग्नयः। रावण महाराज को پتہٕ گوٚو اَتھس پانٛژھ پھِرنا مَتھٕنۍ، گوٚو کَرُن پرٛانایام۔ پرٛانایامم کُریاتھ اُم بوٗ اُم بُوا اُم سا اُم مہا اُم جنا اُم تپا اُم سَتم اوم تتسویتُروریण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् आपः ज्योतिरसोमरतं ब्रह्मोर्भास्वरं शिरस्य। वۄنۍ مرا گٔے کھۄرس تہٕ بٕتھِس کُن دِنۍ پانٛژھ لَوِ ہنا۔ ओम तीर्थे नियम तीर्थमेव समरण बहुते मरण बहुते मान शंसो अर्शो दुर्ति प्राणामर्दस्य रक्षा हनु ब्राह्मणास्पद। वۄنۍ مرا گوٚو پوِترہن لاگٕنۍ یۄس زن انامیکا أنٛگٕج چھِ، اتھ گوٚو پوِترہن دارن کرٕنۍ لاگُن أنٛگجہِ۔ ओम वस पवित्रमस्य शदारमसूना पवित्रमस्य सहस्रदार आयुष्मा वा प्रजा संसदामि राजपोषेण बहुला भवन्ति। वۄنۍ مرا گوٚو ٹیوٚک لاگُن۔ منترارتھا سبلا سنتو پورنا سنت منورتھا شتر۔ اگر زن اتٮ۪ن کانٛہہ آسہِ، کانٛہہ لڑکا آسہِ، تٔمِس اتھِ پانس یۄس زن یزمان اتٮ۪ن آسہِ، اگر برہمُن اتٮ۪ن اُپستِت آسہِ نہٕ تیٚلہِ گوٚو أمِس کٲنٛسہِ اتھِ پانس ٹیوٚک لاگناوناوُن۔ منترارتھا سبلا سنت، یُس زن یزمان آسہِ أمسٕے لاگہِ ٹیوٚک۔ منترارتھا سبلا سنتو پورنا سنت منورتھا شتروٗنام پدِناشتو मितॄणाम् उदयस्तवायुरवरोजमैश्वर्यम् एतातृत्यमस्तुतिः जीव त्वं शरदः शतं रक्षानु ब्राह्मणस्पतिः। वۄنۍ مہرا گوٚو پتہٕ نارِ ون گنڈُن۔ यदः बन्धनं दाक्षायना हिरण्यं शतनीकाया सुमनस्य मानव तन्मा आबन्धनमी शत शारदा आयुष्मान जलादिश्चिर यथा रक्षस मे केशव सविता सज धर्मा रक्षस मे केशव प्राणधनानि यानि रक्षस मे केशव सविता सज धर्मा रक्षस मे केशव प्राणधनानि यानि रक्षस मे केशव चोभय लोकवीरां शमनो भवत् भवत मे दपदेशं च रक्षानु ब्राह्मणस्पतिः। नार् वन गंडित मारा गो वۄنۍ پٲنۍ پانے پانس ٹیوٚک لاگُن۔ ओम परम आत्मनि परशुक्तमाय पंचभूतात्मका विश्वात्मनि मंत्रनाथ आत्मनि नारायण आधार शक्ति समर्पणम गंधो नमः गंधलीपनम नाथ स्मर पारचना त्रावन गंधलीपनम निवा अर्घान पोषण मुस्कान मर हतम थवन मर कलस्पर अर्घो नमः पुष्पम नमः। यम जन अतन यम गृहस्थ पनुन गृहस्थ छु यमन गछ वۄنۍ सारनी टेक रछान करٕنۍ नारवन बंधान गंडٕنۍ सारनी ٹیوٚک تہِ تہٕ نارون تہِ۔ پتہٕ مرا گوٚو یُس زن رتن دیپ اتٮ۪ن چھُ یہِ ژونٛگ چھُ اتھ کُن ٹیک رچھان تراوٕنۍ۔ सुप्रकाशो महादीप सर्वतस्तमरापः प्रसीदा मम गोविंद त्रावन रतन दीपस कुन टेक रचना सुप्रकाशो महादीप सर्वतस्तमरापः प्रसीदा मम गोविंद दीपोऽयं परकल्पितः। अथस पारचन पत त्रावٕنۍ पोश बरगना अथ रतन दीपस कुन। वۄنۍ مرا گوٚو دُپس کُن ٹیک رچھان تراوٕنۍ بیٚیہِ ارگہن پوشان۔ वनस्पति रसा दिव्यो गंधाढ्यो गंधभक्तमा आधार सर्वदेवानां दोपोऽयं परकल्पितः। वۄنۍ مہرا گوٚو سوٗریہ بھگوان سُنٛد دھیان کٔرِتھ أتھۍ نیرِ مالس منٛز یتھ منٛز تۄہہِ یہِ سنہِ پوتُل تھوٚومُت چھُ اتھ منٛز تراوٕنۍ ٹیک رچھان بیٚیہِ ارگہن پوشان۔ नमो धर्मनिदानाय नमः सोकृते साक्ष नमः प्रत्यक्ष देवाय भास्कराय नमो नमः अर्घो नमः पुष्पम नमः। وۄنۍ مہرا گٔے کولہِ ہن تُلٕنۍ یتھ منٛز یہِ ویٚشٹُر تھوٚومُت چھُ یُس زن ہُتٮ۪ن کلشس نِش چھُ سُہ چھُ تٔتھی تھاوُن۔ یہِ چھُ بدل کول ییٚمہِ سۭتۍ تُہۍ وُنیُک تام یہِ کٲم وٲم اتٮ۪ن اتھ کران ٲسوٕ، یِہوے کولہِ ہن یا گِلاس آسہِ اتھ منٛز چھِ ویٚشٹٕرۍ ہن یہِ تُلُن کھوورِس اتھس منٛز دٔچھنِس اتھس منٛز رٹٕنۍ ارگہٕ پھلہِ ہنا تہٕ یہِ اتھ دٔچھُن اتھ چھُ رٹُن اتھ سنہِ پۄتلِس پٮ۪ٹھ کَنٮ۪تھ تہٕ کھوورِ اتھ سۭتۍ چھُ أتھۍ دٔچھنِس اتھ پٮ۪ٹھ تراوٕنۍ پانٛژھ قطرہن یُس زن أمِس بھگوانس پٮ۪ٹھ پیٚیہِ۔ ओम यत्रास्य माता न पिता न बन्धुर्भ्राता पिनु सुरः जनश्च नाज्ञायते यत्र दिनं रात्रि तत्रात्मदीपं शरणं प्रपद्ये आत्मनि नारायण आधारशति दीपोदुपसङ्कल्पाच्छिदिरस्तु दीपो नमः तदोपो नमं तत्सब्रह्म अतीतः वचदवदे फाल्गुनमास कृष्णापक्षे महापर्वणि त्रयोदश्याम् ओम महापर्वणि ओम कुजतम कुमारा सरान्यत महागणपति कुमाराय श्री सरस्वती लक्ष्मी विश्वकर्मण्य हर्जताभ्य प्रजापति ब्राह्मणी कलशदेवता ब्रह्मा विष्णु शैतव चतुर्वेदेश्वर सानुचल रथपति नारायण फाल्गुनी शक्त्या चक्रिणी क्रियास्था गोविंदा दुर्गा त्रुमुखा वर्णा यमुन पर आग्नेय शांता दिव्या पितृगणया चदाभ्या कालरात्रे तहरात्रे राग्निरात शिवरात्रे भर्व्य पर्वे देवपत्र वडकनाथ अग्निबोध बलिभ्य दक्षिणे अग्निवेताल राजाय नंदते बहुखात केशर पश्चिम स्थान पाक स्थान क्षेत्रपाल वायव्य मंगल राजाय वत्रे योगिनी बलिभ्य ईशान्य विश्वसेना वरदी जयक्षिणा पाताली तेजाय मध्य चंडाय समस्त शिवरात्रि यागदेवता विष्णु पंचायतन देवताभ्य अभंकरे देवी क्षमंकरे भव सर्वशत्रघातिनी हराशाधिपति अमुक भैरव आत्मनो महमनाकायोपहर्जता पापनिवारणार्थं शिवरात्रि व्रत निमित्तं दीपदूप संकल्पाशिद्रस्तु दीपो नमः तदोप नमः। वۄنۍ مرا گوٚو کرُن کھووُر کُن یہِ تیل پھلینا اتھس منٛز رٹٕنۍ اتھ چِلمچی منٛز پان رچھان دیو پیتر دیُن یِم زن پیتر آسن یِم زن یہِ سنسار ترٲوِتھ گٔمٕتۍ آسن یِمن تریشاہن دِنۍ۔ کھووُر تھاوُن یِوان یہِ دٔچھنِس اتھس پٮ۪ٹھ تیل پھلہِ ہن۔ تہٕ کھوورِ اَتھٕ سۭتۍ ترٛاوُن أتھۍ دٔچھنَس پٮ۪ٹھ پان قطرہن یُس زَن اَتھ چِلمچی منٛز پیٚیہِ۔ नमो महानमा पितृभ्यः पृथ्व्यो नमो धर्माय विष्णुभ्यो नमो यमा रुद्राय कांतारपतये नमः। ओम तत्सब्रह्मादेता वचदवैद्यः फाल्गुन मासस्य कृष्णापक्षस्य महापर्वणि कुहरा सरासरानितहं करन्त्यु पितॄन् पित्रे पिता महाय प्रपिता महाय व्रत प्रपितः मात्रे पिता मह्यौ प्रपिता मह्यौ व्रत प्रपिता मह्यौ माता महाय प्रमाता महाय व्रत प्रमाता महाय माता मह्यौ प्रमाता मह्यौ व्रत प्रमाता मह्यौ समस्त समस्त माता पितृभ्यो द्वादश दैवतिभ्यः पितृभ्यः शिवरात्रि व्रत निमित्तं दीप सदा दोप सदा। यिथै पा यमिस पेतर यम जन पत कुन गमित आसन तिमन तरपनहन दिज तो पत थवन खशान पत्थर तो करन दक्षुण कुन योन दक्षुण योन करथ यस खशान अथ मज या कवलहन या गिलास अथ मज त्रावन टेक रचना बे पोश बरगहना त्रेय लट दक्षुण कुन योन करथ त्रयुस त्रेक रचना पोश बरगहना पान रछान थविस मंजस। ओम संवास्रदहम हृदयं संसृष्टं मोना सुभा संसृष्टा तन्वा सन्तु वा संसृष्टा प्राणो सुभा संप्रिया प्रिया तन्वा संप्रिया हृदयान वा आत्मा वा संप्रिया संप्रियात्मत्रय मरात संपत्र पे पान रचना रचना अशेनो अमे खास सत या कावल सत त्रय पान रचना रचना शनिपत्र पे अशेनो प्राण सुते प्राण तथा तेन जीवा मित्रावर्णयो प्राण सुते प्राण तथा तेन जीवा बृहस्पति प्राण सुते प्राण दाता तेन जीवा बृहस्पति प्राण सुते प्राण दाता थे तो पत्थर मारा ये थे तो ये कावलहन पत्थर अत मत थो बे पान रचना दितो यमन सारने यम जन अतन यम यम यह वटुक छो तह यमन सारने कुन दिन लवहन पान लवहन संप्रया संप्रया तन्मम अशेन प्राणसुति प्राणदाता तेन शिव मित्रावर्णयो बृहस्पति प्राणसुति प्राणदाता तेन शिव सारने कुन what कुन अत मत यम जन अतन तम डुलजी वटुक बैरव छो यमन सारने कुन तिमन पान लवहन जीवादहरम परिकल्पयामे नमः। थे तमारा रट तमन दरबत हन ज तो यम अथस मज रटन अथ हिलावन हिलावन मगर दरबत अथस मज रटन। ओम हनाबो वरदे माशरसे माशरदे बहुपादे बहुहरदे सहशरसे ओम बोरांगशिभ्यां भुवसत्रिनिभ्यां सर्मदिमाभ्यां महानामिकाभ्यां जनाकनिष्काभ्यां तपासत्यं कर्तलकर्पिष्टाभ्यां बहुपादे बहुजान्म स्वागुह्यो महानाभो जनारदे दभाखण्डे सतं शरस भूर्वद्याय नमः भुवाशरसे सहसाशकं महाकवचं जनानेत्रं तपासत्यमास्रभृता सूत्रांगशिभ्यां वर्णं तृणिभ्यां भर्गो देवस्य मद्भां धीमहि अनामिकाभ्यां मद्युनाकनिष्काभ्यां प्रचोदयात् प्रचोदयात् कर्तलकर्पिष्टाभ्यां तत्पादे शत्रुजानवर्णं घटं भर्गुनाभो देवशरद धीमहि खण्डे देवनास्कं यच्चक्षुषे प्रचोदयात् सूत्रहृदयान्म वर्णं षोडशे स्वाहा भर्गो देवशिखावश धीमहि कवचं देवनानेत्रं प्रचोदयात् अस्त्रपडापतनयो ज्योतिनत्र रसमुख्यं तुम्राडि ब्रह्मोर्वासनं ब्रह्मोर्वासरं शरसे ब्रह्मोर्वासरं शरसे ब्रह्मोर्भवासरं शरसे ब्रह्मोर्भवासरं शरस्य श ब्रह्मरण्यः भगवति भवादिव शर्वादिव रुद्रादिव शुक्रादिव भीमादिव उमादि सदाशिव पार्वती सहिता परमेश्वर परस्मयो रुद्र अग्निहृदयान्व योहाप्सु शरस्य सायोवनतर्षक यो रुद्र विश्वना कवचं तस्मै रुद्रान्येत्रभ्यो नमः देवास्त्र न्यासं परिकल्पयामि समस्त शिवरात्रि व्रत निमित्तं न्यासं परिकल्पयामि नमः। त्रयं मरायं दर्भित जहन्ज सनु पत्रस ब्रोट कन वह मरा गि दचनस अथस मज रटन दरबि तुज बे तोमल फलहन सत खोवर अथ गि थवन नर पे। ओम भो परशमावाहयामि नमः ओम भो परशमावाहयामि नमः ओम सा परशमावाय नमः ओम भोर्भवस्सा परशमावाय ओम भोर्भवस्सा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् ओम भोर्भवस्सा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् ओम भोर्भवस्सा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात्। ओम ह्रीं श्रीं देवी पुत्री पुत्राय विद्महे क्षेत्रिष्मुखाय धीमहि तना वटको भैरवा प्रचोदयात्। ओम ह्रीं श्रीं देवी पुत्राय विद्महे क्षेत्रेषु मुख्याय धीमहि तना वटको भैरवा प्रचोदयात्। ओम ह्रीं श्रीं देवी पुत्राय विद्महे क्षेत्रेषु मुखाय धीमहि तना वटको भैरवा प्रचोदयात्। ओम तत्सब्रह्म अदेतः वचदवदे फाल्गुन कृष्णापक्षे महापर्व तथा मुखवारा शरान्यता महागणपति कुमार श्रेया सरस्वती लक्ष्मण विश्वकर्मणा द्वारदेवतानां प्रजापति ब्राह्मणा कलशदेवतानां ब्रह्मा विष्णु चातुर्विधि शरस्य सानो चरस्य रथपति नारायण फाल्गुनी शक्ति। चक्रिणी क्रियास्तस गोविंद शत्रुगा त्र्यंबक स्मरण जग्नबल आग्नेय शांत हजना पेत्रगण यातं पत्रगण दपति भुहादिवा सर्वादिवा रुद्रात् पुष्पजतिवा गुरादिभज भीमदिव शमादिव सदाशिव पार्वस परमेश्वरस्य कालरात्र तालरात्र राग्नरात्र शिवरात्र पूर्वी देवी पुत्र वडकनाथ आग्नेय भूतबल्लानाम दक्षिणे आग्नेय वेतालराजस्य धननिति भोगात् पश्चिमे स्थान क्षेत्रपालस्य वायव्ये मंगलराजस्य उत्तरे योगिनी बल्लानाम ईशाने विश्वक्सेनस्य वरदयो जयसेन पाताले तेजस्य मध्ये चण्डस्य विष्णु पञ्चातनयुता अभ्यङ्करे देव्याख्यमङ्करे भवान सर्वस्त्रघातिने हराशधिपति ओम को भैरव आत्मनो महामना कायोपहर्जिता परिमरा आत्मनो वामना कायु पार्जित पाप निवारणार्थम समस्त शिवरात्रि व्रत निमित्तम कलश पूजनम शिवरात्रि याग पूजनम शिवरात्रि याग पूजनम शकन तुमल फलन फिचोदय दरब त्रावन नेर मारस अर्चामहम करषि वहम करषि तुल मरबन तेल फलहन सरशफ वुश्क फलहन तो यह महाराज चौनवनी तरफन छकुन पानस चौनवे तरफ दिर पान फेंको पे दायरत मारा तुलो सरशफ यह वहाने के लिए वह मारा गए धर्बत जहन अगर दरब आसनो पसी तेल गई पोश हन रटो अथस मन मारा दरबहन मरडानो रुद्रान तनो मयस्कृति खेदवीरा नमसा विधिमति यश्चञ्च युहच मनोराय च पिता तद रुद्र प्रणित ध्रुवा ध्रुवा पृथ्वी ध्रुवा सा पर्वता में ध्रुवा विषमित जगत ध्रुव राजा विषामसि त्रय मारा सन पद ब्रोट कन जबन सत परिस इदम आसनम नमा वह मारा गई कलश भगवान कुन त्रावन दरबत जहान मारा महागणपति त्रावन दरबत जहान अगर वन दरब आसन तेल गई पोश बरगान त्रावन कलशस कुन यह कलश होतन कलशे महागणपति कुमारस्य श्रिया श्रेया सरसा लक्ष्म्या विश्वकर्मणा द्वारद्युतान प्रजापति ब्रह्मणा कलशद्युतान ब्रह्मष्णु चातुर्वेदेश्वरस्य सानुचरस्य रथपतिना फाल्गुनी शक्त्या तस्य चक्रेण क्रिया सदस्य गोविन्दस्य दुर्गा त्र्यंबक स्मरण जग्नोपर आग्नेय पितृगणति हुदारहां त्रय मरा दरबत जहान ज़ यमन सारने यह यह वटुक तुम अतन यमन सारने त्रावन दरबत जहान ज़ ब्रोट कन अगर दरब आसन तेल गई पोश बरगहान त्रावन कालरात्रा तालरात्रा राग्नरात्रा शिवरात्रा पूर्वी देवी पत्र वाटकनाथस्य अग्नि भूतबलानां दक्षिणे अग्नि वेतालराजस्य ननदे बहुखात्केश्वर पश्चिमे सदान क्षेत्रपालस्य यमन डुल जन त्रावन डुलिस त्रावन जन अतन यह वटुक देवता यमन सारने त्रावन दरबत जहान ज़ ब्रोट कन अगर दरब आसन तेल पोश बरगहान क्षेत्र जबान से गस परन इदम आसनम नमा सारने त्रावन या त्राय ब्रोट कन तत् परन इदम आसनम नमा क्षेत्रपालस्य वायव्ये मंगलराजस्य वत्रे योगिनी बलानाम ईशाने विश्वसेनस्य वरदे जयसेन पाताले तेजस्य मध्ये चण्डस्य समस्त शिवरात्रि देवताना विष्णु पञ्चायतन चन्द्र अभ्यङ्करे देवाख्यमङ्करे भवान् सर्वशत्रुगाने हराशधिपति अमुक भैरवस् इदम आसनम नमः सब इदम आसनम नमः रटि मारा वह नवि सर बे दरबत जहान अथस मज अर्घ फलहान सत तो खोवर अथान थवन बे पे कन ओम महाकाल महागणपति भवादिवा सर्वादरुद्राग्दपारस महागणपति कुमाराय श्री सरस्वती लक्ष्मी विश्वकर्मणे द्वारजुता प्रजापति ब्राह्मणे कलजुता ब्रह्मा विष्णु चातुर्वेदेश्वराय सानुचरपति हराय फाल्गुनी शक्त्या चक्रिणी क्रिया स गोविंदाय दुर्गाय दुर्गाय त्र्यंबकाय वर्णाय जग्नपुरुषाग्नि शांतादिव्याय पत्रगणित कालरात्रि तालरात्रि राग्निरात्रि शिवरात्रि त्रय पूर्वी देवी पुत्र वडकनाथ अग्नि बोत बलेभ्य दक्षिणे अग्नि वेताल राजा नदी बो घातकेश्वर पश्चिमी स्थान क्षेत्रपालाय वायव्य मंगलराजा वत्रे योगिनी बलेभ्य ईशान्य विश्वसेना वरदी जयसेना पातले तेजाय मदी चंडाय समस्त शिवरात्रि यागजुता विष्णु पंचायतन होताभ्य अभ्यंकरे देवी क्षमंकरी भवंस हराश देव ओम कुबैरव महागात्र अर्घाद वर्ग यशमानि वा छकन अर्घहन नख पे दरब रटन अथस मज यशमानि वा पूजा मे वह गई इस दरबहन अथस मज अत गई सत बे अर्घ फलहन रटन तो खोवर अथान थवन बे पे कन यमा रुद्राय तवश्यकपदने क्षेद्वीरा प्रबला महीमते यथाना शमसे दपद चतुर्पदि विश्वं पुष्टिग्रामे अस्मिन्नानं त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धूनां मृत्युर्मुक्षीमां महागणपतिं कुमारं श्रियं सरस्वतीं भगवति भवन्तिमां सर्वदिमां रुद्रदिवं पुष्पदिवम् उग्रदिवं भीमदिवं उमादिवं सदाशिवं पारस परमेश्वरं महागणपतिं कुमारं श्रियं सरस्वतीं लक्ष्मी विश्वकर्मणं द्वारदेवता प्रजापति ब्राह्मणं कलशदेवता ब्रह्मा विष्णु रात्रिवेदेश्वरं सानुचनं राधिपति नारं फाल्गुनी। शक्ति हस्तं शक्ति सहितं चक्रेण चक्रेण क्रियास्तं गोविन्दं दुर्गां त्रं कमलं यज्ञबल अग्निशान्तः दिव्यत्रिगणयः कालरात्रिं तालरात्रिं राग्निरात्रिं शिवरात्रिं त्रयोदशां पूर्वे देवे पत्रवड्कनाथम् अग्नयी भूतबलान् दक्षिणे अग्निवेतालराजं नन्दति बहुखात्केश्वरं पश्चिमे स्थान क्षेत्रपालं वायवे मङ्गलराजम् उत्तरे योगिनी बलान् ईशाने विश्वसेना वरदयुजयसेनं पाताले तेजं मध्ये चण्डं समसे शिवरात्रि देवता विष्णु पंचायतन देवता अभ्यंकरे देवी खमस्कात्मनि यह राजा अमुक भैरव महागायत्र हरकादमर्का आवाहयिष्यामि ओम आवाहय। भाई महाराज गो पोशहन तुलनि यम जन अतन यह वटुक नाथ छु अमिस गई पोशहन या अगर बबरे काठ आसि अमो सत आवाहन करुन पोश बरगहन यमन कुन त्रावुन। कुला कुलपदे योसा पालकाबोध विग्रह चिदानंद सपूर्णं वंदे वटुक भैरवं त्रावण वटुक नाथ कुन। नत्यन्तं भुजयुगलेन दग्धतालं पञ्चशां दहनापतङ्गकोटिवासं सदपत्रादिजगखड्गचर्महस्तं वीरीशं वटुकम् अभीष्टदं प्रपहदे। पूर्वे वटुकाय नमः। अहमावाहयामि चाग्नये भूतबल्लगणं विभुं शवासनं रसभुजं भगताभयवरप्रदम् अग्नये भूतबल्लिभ्यो नमः। त्रावण पोष बरगान आवाहयामि वाक्त्रैकम् अग्निवेतालभैरवां खरकर्णं विशालाक्षं दक्षिणे विघ्नहारिणं दक्षिणे अग्निवेतालराजाय नमः। वह गई यम टुल जाय अतन यमन ब्रोंठ कन गई त्रावन पोश बरगहन यमन टुल जन यम जन भैरव यमन ब्रोंठ कन बे गो वटकुनाथस त्रावन पोश बरगहन ब्रोंठ कन त्रावन आवाहयामि नन्दतिं त्वां बहुघातकेशरम् उग्रतमश्रं महोजस्कम् अष्टबाहुं शवासनं नन्दति बहुघातकेश्वराय नमः। आवाहयामि वारुण्यां त्वां थानक्षेत्रालपालकं त्रिलोचनं पञ्चवाक्त्रं मुण्डखाडगदहाय पश्चिमे स्थानक्षेत्रपालाय नमः। आवाहयामि मङ्गलेशानां पञ्चवाक्त्रं कपालेन षड्भुजरखतवरणं त्वां वायवे वायवे मंगलराजाय नमः। योगिनि बलवृन्दं तां प्रपद्येऽहं चतुर्भुजम् उत्तरे योगिनि योक्तां नित्यजेतप्रियां प्रभुम् उत्तरे योगिनि बलिभ्यो नमः। विषक्षेणं प्रपदेहं पञ्चवास्त्रं भयानकम् अष्टबाहुं दीर्घनासम् ऐशान्यां सदेदाय ईशाने विषक्षेणाय नमः। जयक्षेणं प्रपन्नोऽहं त्रिनेत्रं सुगुराननं आकाशे विघ्नभीतिघ्नं प्रीतसानकृतचेत् ऊर्ध्वे जयक्षेणाय नमः। पोषाने त्रावण अहमावाहयामि पाताले स्वामिनं तेजभैरवं त्रिनेत्रं प्रेतमदानयोधविराजे पाताले तेजाय नमः। आवाहयाम्यहं चण्डं चण्डेश्वरं सप्तवाक्त्रं विशम्भोजं भक्ताभीष्टभयः प्रहत् मये मदे चण्डाय नमः। वै महाराज गोत्रावण पोषण ओम गणं कलशस कुन पोषण हम आवाहयामि मरव्राधनताग्रय कलश जन होतन थोमुत अथ पोषण आवाहयामि मरव्राधनता ग्रय मम लक्ष्मी पते भुवनकारणम प्रमेयम त्रावण कलशस पोषण वाहयामि मरव्राधनता ग्रय मम लक्ष्मी पते भुवनकारणम। जन्म प्रमेयम आदिम सनातन तन प्रणवाहं सनातः पुरने द्रवाः कर्वताशसहस्ररपमदेयम परहं सकलतो द्विविधाः वरेण्यम वर हकाः प्रणके सरस मेमोरे तिम शिव सगः तब मह मणिभूषितः ग्रीम कौम दके कमल कोम्बुरज ग्रह तम कर्ष समसर शिव भगवान किल कलशस्पोषण गोड यथा वदहन मचनः दुपहते अव यतः शतमवपशदथ वचार्जमलदुरः चतुर्व्यबोध परमात्ममुरते सर्वविघ्न ननाथ परमेश्वर वशाकलशपोषण गच्छमेहं कुरुदयां प्रतिमाहं भुज स्वपूजा ग्रहान मदन ग्रहक मया देह अवाहयामि मनुष्य निबमत् मबेहं माया पुरे हृदय पकर्ष निवेशनम श्रद्धा न देह विमल तुजलार्भिषेकम पावाश पुष्पवदन हर मर चियाह वै गोसाई पदस पोषण द्रावण अमलिंगे द्रभाक्ष दयाखिनम त्रमेह कम सानम विदाय भवम विहितम पुरहर सर्वे शिवेष्ममयरस कमलादिरोढः पूजा ग्रहान् भगवान् भव मे ते पदसि पोषण भूमे जलाः पवनात् अनलाधिमां उष्ण शतः हृदयतः गगनात् समेते लिङ्गे त्रसन मणिमय मदनः ग्रहार्थं बखते कलह भगवान् करुषः निदाः पदसि पोषण तुम सर्व गोहाश भगवान किल हयामि यथा विजुनेन वहाय गूढः यथा वदहन मथनात् उपहते अवाहितोऽस्मि तथा दिशतु मां तव मूलमालाधरः चिद्विभो परमान् तमोहर्ते सर्वज्ञ सर्वकरणाः दिशुभो स्वभावे लिङ्गे त्रसान् मणिमये मदन ग्रहार्थं भगते कलह भगवान् कुरुष पवशः निदान त्रवण पोषण पोषण मरसन पदेश्वर भगवान पार्वती नाथ भक्तानुग्रहकार कः स्मदहयानुरोधेन सन्निधानं कुरु प्रभो भगवान पार्वती नाथ भक्तानुग्रहकार कः अस्मदयानुरोधेन सन्निधानं कुरु प्रभो भगवान पार्वती नाथ भक्तानुग्रहकार कः अस्मदयानुरोधेन सन्निधानं करो प्रभो रोज मर अचदरित ओह्या भगवान स्कोन मगर रोजन अदरित भगवान स्कोन ओह्या मयो भगवान यथा होतु यथा हो यत्तु गायत्रीं त्रिसमुच्चारित मनसा चन्द्रदीपानां दीप आत्मनं पूजं तेजरूपं तथा प्रतिमा उष्कफलेन तम्लफलेन शक्य नाकपेठ मारा यवहानी क्रिया रिट मारा अर्घफलेन अथवा तम्लफलेन अथस मज खोर अथ रटो कावलहन तो पारस छन त्रो अथस पे यह तोमुल तो पोन त्रो वापस अत कावल मज। शन्नो देवीरभिषयापो बहन्तो पितैषं योरभिषवन्तन थयु मर पत्थर। वۄنۍ ترٛٲیِو اَتھ لایہِ، اَتھ کاولہِ منٛز لایہِ پھٔلۍ ہنا، کۄنٛگرٕ چھَنا، سرو اوشدی، بیٚیہِ چھَس درب منٛزس، بیٚیہِ چھَس پانہن منٛزس۔ یِم چھِ پانٛژھ چیٖز یِمو سۭتۍ چھِ وۄنۍ بھگوانس کھۄر چھلٕنۍ۔ کٔرِو نمسکار ہن گۄڈٕ بھگوانس کُن۔ بھگونتا پادم پادم پاد۔ تُلِو مہراج وۄنۍ یہِ کاولہِ ہن، اگر اَتھ یہِ پوٗنۍ مۄکلہِ یَتھ منٛز یِم لایہِ وایہِ ترٛاوٕ بہٕ تۄہہِ، کۄنٛگہٕ ٹیٚکہِ ہن ترٛٲوٕ، سرو چھُ بَنان، اگر مۄکلہِ بالٹیٖن منٛز چھُ نوٚو پوٗنۍ تُلُن، بیٚیہِ چھُ ترٛاوُن یِتھَے پٲٹھۍ۔ ترٛٲیِو اَتہِ منٛز سانہِ پَتَس پٮ۪ٹھ پان رچھنا رچھنا مہراج۔ اوم ہرنورناشتیا پاوکایا سوجاتو کشیپو یاسندریاگنم گربم دتیر وِروٗپاثنا پاشم سونا بھونتو یاسم۔ ترٛاوُن پان قطرہن قطرہن سانہِ پَتَس پٮ۪ٹھ یاسم دیوا دیوی گرٛہنمنتی بخشم یا انترکشے بہودا بھوت یاگنم گربم دتیر وِروٗپاثنا اپاشم سونا بھوت یاسم راجا وھرونو یاتی مدے ستیانتے اوپشنجنان یاگنم گربم دتیر وِروٗپاثنا اپاشم سونا بھوت शिवेन हमाचक्षुषा पश्यतापा शिवाय तना उपपृषत च मे मदोज शुचोयो पावकासना पाशं सुनाभ शं सुनाभ हन्त भवति भवादिव शर्वादिव रुद्रादिव श्रुदिव उग्रादिव भीमादिव उमादिव सदाशिव पार्वती सदा परमेश्वर पादम नमः पाद परुण सुमारा पादम नमः पादम नमः पाद। थयो कावलहन पथर पाहन त्रवित बेय थयोस मंजस त्रवित देव वन कलश भगवानस कुन युस जन कलश होतन छु त्रोमुत अस कलशस कुन देव लवहन लवहन मगर परन गज जबान सत पादम नमः पादम। महागणपति कुमार श्री सरस्वती लक्ष्मी विश्वकर्मण्य दोहार्जुदा प्रजापति ब्रह्म कलश देवता ब्रह्मा विष्णु चातुर्वेदेश्वर सानुचर रथपति राज अश्वजी प्राकाम सैत पद्मनाभ दुर्गा त्रुमका वर्णा जगनपर अग्नि शांता दिव्य अग्नि शांता दिव्य पितृगण हजुदाभ्य पादम नमः पादम नमः पाद। देव महाराज यमन अतन सारनी वाटको बाहेर वाटको नाच कुन युस जन वाटको राज अतन यम जन यम भैरव इत्यादि यमन सारनी कुन दिन लवहन लवहन क्षेत्र पालन कुन दिन लवहन सारनी कुन लवहन लवहन जबान सह परुन पादम नमः पादम नमः। देव पान लवहन लवहन नमः कालरात्रे तालरात्रे राग्निरात्रे शिवरात्र शिवरात्रे पूर्वे देहि पुत्र वडकनाथ अग्नि बोधबलिभ्य दक्षिणे अग्नि वेतालराज नंदति बहु खादकेश्वर पश्चिमे स्थान स्थान क्षेत्रपाल वायव्ये मंगलराज वत्रे योगनि बलिभ्य ईशान्य विश्वसेना वरदे जयसेना पाताले तेजाय मध्य चंडा समस्त शिवरात्रि हगदेवता विष्णु पंचहतन हगदेवता अभंकरे देवी क्षमस्कातन हराज पति अहंक भैरव भाई हगद्र साद्र हरगाद वर्गा पादम नमः परम गस पादम नमः पादम नमः पादम नमः पाद शीशम त्रय मारा पाहन सारे नेर मारस मज युस तथ कावले मज बचोमुत पून छु यह त्रयु अत चुलमची मज यह नेरमाल अत नेरमाल वन अम पे अत ग्राय हना कड़न यथ कावले पे नो पून यथ त्राउन बे तुमल फल हन दशनस अथ मज रटन खोरिस अथ मज कावले हन रटन पार छन हेत पे दशनस अथ पे पार छन त्रावन पे वापस त्राउन बे कावले मज शन्नो देवीरभिष्टि हपो बहन्तो पितैषं योरभिषवन्तु नः। वह महाराज त्रयु अत कावले मज ओम दोद आपा क्षीरम कुशाग्रान गेव रछन ओम दोद रछन गेव रछन जामु दोद रछन तुमल फलहन वुष्क फलहन अथ कावले मज त्राउन तो अम सह भगवानस बुथ छलन। नमस्कार हन करू भगवानस कुन सारनी देवताहन कुन करू नमस्कार हन त्रै तुलिव कावले हन अथस मन त्रयु अत सोन्य पत्तस पे पान रछन रछन तेषा वयम रुद्रम यज्ञ साधना अंक काम्यवासी नेहा वयम आर्य खोर अथ गि घंटा वाई शंख शब्दाना तह दिनावन खोर अथ घंटा वाई तो भगवान दक्षिण अथ पान रछन रछन त्रावन यह दोद पून तेषा वयम रुद्रम यज्ञ साधना घंटा शब्दान शब्दान त दिन तेषां वयं रुद्रं यज्ञ साधना अंकाकामवशिनिहा वयम् आर्य अस्मदेवं हिरो अशत समो देव वृणीमहि अपोहिषमयो भवस्नानावृत ददातना महिरणाथ युवा शुवातामु रास तस्य बाजिद्रव क्षेत्रे महतरा तस्मा महारंगा मामा वो यस्य क्षया जन्मथा अपोजनता भगवान भवति वैष्णव देवकृत भारत परमेश्वर इदं वो आर्यम माथय मारा कावले हन पाथर दद महान अगर दोद मोकल्योमुत आसि जामु दोद मोकल्योमुत गेवरस मोकल्योमुत आसिस वुष्क फल मन बे त्रयुस बे फलना त्रयुस मंजस बे त्रयु दद रछन देव वन कलश भगवानस कुन अमि वेस्ट सत लवहन लवहन मगर खोर अत सत गई घंटा शब्दान शब्दान त दिन दक्षिण अत सत गई लवहन लवहन त कलश भगवानस कुन दिन। महागणपति कुमार श्री सरस्वती लक्ष्मी विश्वकर्मन जबान सत गि परुन इदम वो अर्घ्यम नमः इदम वो अर्घ्यम बस छुस भगवानस बुथ छलान। महागणपति कुमार श्री सरस्वती लक्ष्मी विश्वकर्मना हर्युदा प्रजापति ब्राह्मण कलशयुता ब्रह्माष्ण चातुर्विदेश्वर सानुचर रथपतिना अश्वज प्राकाम देशदा पद्मनाभा दुर्गे त्रुमुखवर्ण यज्ञ परश अग्निशातादया पितृगण याद वन दियो वाटकुन आथस कुन लवहन लवहन। कालरात्रे तहरात्रे राग्नरात्रे शिवरात्रि शिवरात्रे पर्वे देवी पत्र वाडकनाथाय पुत्रे वाडकनाथाय दी यमन सारनी कुन पान लवहना दिवन शाबार अग्निम बोध भले ब्या युस जन अतन यह वाटको राज छु यम जन तत प्रत कह चीज़ पन्ने रीति अनुसार थोमुत छु यमन सारनी दिन लवहना देवी पत्र वडकनाथ अग्नि बोध बल्ला दक्षिणी अग्नि वेताल राजा नन्नति भोकात किशोर पश्चिम स्थान क्षेत्रपाल वायव्य मग्न राजा वत्र योग्न बलिबा ईशान विश्वसेना वरद तयसेना पाताली तेज मध्य चंचला समस्य शिवरात्रि द्युता विष्णु पंचात्न भंकरे देवी खिमसार यरदम कबहर यदम वो अर्घ्यम नमः यदम वो अर्घ्यम नमः शाबर अमत्र दद पारसिंग त्रेत होत क्षेत्र पालन कावल जुछदन स्वयं निश उमन त्रय मजस दद पाहन यदम वो अर्घ्यम नमः वह मारा गए तुलिम पाहन मारा युस जन अतन पाहन बाल्टन अमज गए पाहन तुलिन गो सन पत पे पाहन छारा छन त्रावन देवावारो हमारो शंख तेषां रूपा नमः स्नेह वयामय हजब्रद्विषदावर्य शर्मः वर्मा छिदरास्मभ्यं वयं सशनापोदनवना शना सन्तेनोप्य शना समुद्र्या आपा शमुना सन्दकोप्य महागणपति कुमार श्री शरद लक्ष्मी विश्वकर्म्य द्वारदा प्रजापर ब्रह्मरात्र विदेशर सानुचर अधिपतिना फाल्गुनी शक्त्याता चक्रिणी क्रिया सा गोविंदा दुर्गा त्रुमुखा वर्णा यज्ञ पुरुषा अग्नि शांता दिव्या पैतृगण देवता कालरात्रे ताररात्रे रात्रे शिवरात्रे पूर्वी देवी पत्रवाटकनाथ दक्षिण अग्नि बहुत बलेब्या वचो थो त्रो कलशस पान कतरहना मजस यम जन अतन यम वाटको राज यमन सारने त्रो पान कतरहना मज अख फेर हर शाबर जबन से पृझोस आज मुनियम जलम नमा डुल जन त्रावन जन वाज अतन नोट छो यह सा यह लकड़ हगरहन कह सारने त्रावन पान कतरहन मजस अग्नि शांतादिव्य पत्र पत्र बोध देवी पत्र वडकनाथ वडकनाथ अग्नि बोध बलि दक्षिण अग्नि वेताल राज नरति बहु खाच श्रा पश्चिम स्थान क्षेत्र बल वायव्य अखक फेरना वायव्य मंगल राजा वत्र योग्नि बलि ईशान विश्वसेना वरदि जयसेना पाताली तेज मध्य चंद्र समस्त शिवरात्रि विष्णु पंचायतन जदा अभ्यंकरी देवी खिमंकरी बाणकात्मी हराशपति हमका भैरवा आचमनि हम नमः बे तमारा पत्थर त्रे तम साइन पत्तस पे वोत पान छान छान इदम पितरे मोरतम चेति वचो सदरसिधियम रुद्र वरदानं रासाचन रासावहचन अमृतम ऋतिर्भोजनं तन्मे तोका तन्यामृत इदम आपा प्रवत यस्मिन् यदहम पितरोह यदा शिववतां महागणपति कुमार श्रेय सत्य लक्ष्मी स्वामी द्वारका प्रजापति ब्रह्म देव लव्याना अमे कावले मज यह भगवान फोन सह वन दिव सारने कुन लव्याना पान लव्याना महागणपति कलशस कुन महागणपति कुमार श्रेय सत्य लक्ष्मी या त्रोस पान रछाना मजस ये कलश गड़ अतन थोमुत कलशुक गड़ ये मज डून वून थोमुत गोडनथ तो तथ पान कतरहना मज महागणपति कुमार श्रेय सत्य लक्ष्मी विश्वकर्मण्य द्वारका प्रजापति ब्रह्मणि कृष्ण चातुर्विदेशर सांचरद फाल्गुन सर क्रिया स गोविंदा दुर्गा त्र्यंबकवर्ण यगणशदा पैतृगण देव सारन कुन सारन त्रै बे अख फेरना पान कतरना अमी कावल सत कालरात्रि ताररात्रि राग्निरात्रि शिवरात्रि ध्रुवरात्रि पूर्वी देव पत्रुबड़कनाथ अग्नि बोधबल दक्षिणे अग्नि वेताल नदी भोगात कृष्ण पश्चिमी स्थान बल क्षेत्र वायु मंगला उत्तरी योग बलिभ्या ईशान्य विश्वसेना वरदि जयसेना पाताल तेज हाय मध्य चंडा समझ शिवरात्रि यह विष्णु पंचतन अभ्यंकरी देवी कृष्णात्म हराषदपति ओम कुमार मंत्र स्नानं परिकल्पयामि नमः। वह गो अत बाल्टनस मज महाराज त्राउन अख गो पून थवन बे गो दद ओम दद जामुत दद रछाना रछाना अत बाल्टनस मज त्राउन ओम दद जामुत दद गेव माछ रछाना लाय फलहना सरशफ तेल वुश्क दान अगर आस दान फलहना द्रमन बर्ग हना आस मिर्च पींत हना बसम रछाना मेवा हना कैंसा चीर तथ पोनिस मज त्राउन शक्कर पींत हना शक्कर आस शक्कर फलहना त्रो अत मंजस कोफुर पींत हना त्रो अत बाल्टनस मज सर्व औषधि त्रोवस टेक रछाना त्रोवस पोश बर्ग हना त्रोवस यम 21 चीज़ बनान अम सत भगवानस स्नान कर। तुलियो यम सारी चीज़ अत मज त्रवित गि पे अमी बाल्टन मज पून तुलन त्रावन सने पत्तस पे ओम वरोना पाशम त्रावन पान रछान खोर घंटा वाइन शथाया अथ वयमद आदित्य व्रते तवानाकाशो आदित्य येषां पया पृथिव्या पया उषदेश पया देवन्तरक्ष पयोदा पय प्रदिशा सन्तो मह्यं ददे ग्राप्नो आकारेशं जिष्णुनाश सेवाज सुरभिना मुखाकारद प्रन्ना आयुषदरे घृतावते भवानानाम अपाशयव त्रावन सने पत्तस पर पान रछान रछान यथा घंटा शब्दान शब्दान्ते दिवन पृथ्वी मदो। सर्वे द्यावा पृथिवी वरुणस्य धर्माणा विश्वकम्ब हजारी बोरे रेतासां मतो वाता रेतायते मतो शरन्तेसां मादरणासन्ता उषेते मतो नक्षमत्ससा मतो मत्पार्थिवामराज मतो देवराज सोना पिता मतो मा अन्नो वनस्पतिर्मतो मानो असो सूर्य मातृकावो भव तदशरूपम् अमृतं शुचि व्यस्तस्रदर्देवता सम्राराना लोमाने षड्वर बहुदाना तोकामाभि अगस्यमसा भवनराजा हरक्षोहना वाजेदं हजग्रमित्रं प्रति उपयामि शर्मा शीशानो अग्निकृत समृदासोनो देवा सरेशपतो नत तुलुषि सुमदैव तो गोसावा देवा निर्म्य प्रियातन्वद्वि पितृलोकं प्राणाय हीनस् यवोषि यव यस्मादिशं यवाय रतिम पितृशनं तलोकं मासात्रणाम शीदान्यसि दीनो हि दीनो देवाना दीनो हि यज्ञ दीनो हि यज्ञपतिं दीनो हि मा यज्ञ दिवसा सवितो प्रस्म पूषणादाभ्यं खण्डत् खण्ड पुर पुरुष पुरुषस्परि एवानन्तर्भ्य प्रतन सहस्रेण शतेन आक्रमे वाच अग्ने पृथिवी मेषा मिषारुजातम भूमा मनस मत गژھِ उच्चारण करन ओम नमः शिवाय ओम नमः शिवाय त्रावुन भगवानस फोन यिथे पٲٹھۍ आक्रमे वाचा पृथिवी अग्ने मेषा रुजातम भूमा यथा वय बृहि यथा खनेम देवाय अहं प्रसद भस्मन या फल नीरे अफल अकुश कुशन च बृहस्पति प्रसद तारा मुञ्चतम हसा शर्कराभि शर्कराभि रव मगाभि शर्क वत्सदेन जीवा हवाग्रन्थेन दालं सरस्वती देवाग्नेन पंचविश्वेन पंचदुहागं पंचनहमानि अमृता वो अनु पंच पंचदश पंचदशेन कल्पता समानमूर्तिनि अविलोकमेकं समुद्रा दुर्मित धर्मेर्मधुमा वदलहदपां पां शुना समा अमृत मनहटात्कृतस्य दामागुहं यदस्य जीवा देवान अमृतस्य नाभ्यं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर् उर्वारुकमिव बन्धुनामृतोर्मुक्षिमं या औषधया प्रथमजा देवाभ्य अस्त्रियुगं पुरामनेन बभ्रूणां शतं दामानि सदा गन्धद्वारं दूरादर्शं नित्यपुष्णकरेषन्मिश्रं सर्वभूतनाथामेव पाहवे पुष्पावती प्रसोमति फलिनी फलावता अश्व एव सजिद्विरोधा पारायष्ण गन्धद्वारं दूरादर्शं गन्ध पारायष्णव पारायष्णव पारायष्ण ओम असंख्यता सहस्राणि योरत्र भूम्यायं तेजं सहस्रयोजने वदन्वन् एकविंशति स्नानं परिकल्पयामि नमः पञ्चदश स्नानम् असंख्यता सहस्र योरुद्र अद्य भूम्यायं तेषं सहस्रयोजने वदनवाणि यो अस्मिन् महति अर्णवि अन्तरक्षि भव तेषां सहस्रयोजने वदनवाणि ये नीलाग्रीवाशिति कण्ठादिवं रुद्रा उपाश्रिता तेषां सहस्रयोजने वदनवाणि यो नीलाग्रीवाशिति कण्ठा शर्वा अद्याखिमाचरा तेषां सहस्रयोजने वदनवाणि ये वन्येषु शिल्पञ्जरा नीलाग्रीवा विलोहिता तेषां सहस्रयोजने वदनवाणि ये अन्येषु विवेदन्ति पात्रेषु विवतो जना तेषां सहस्रयोजने वदनवाणि ये भूतानामधिपतो विश्वखासाकप्रदिना तेषां सहस्रयोजने वदनवाणि ये पथेन पचरक्षया एडामृडाय वेदो तेषां सहस्रयोज वदनवाणि यत्र धान्ये प्रचारन्ते सकलावन्तो निश तेषां सहस्रयोजने वदनवाणि य यथावन्तो वा भूयां सवादिशो रुद्रावीते तेषां सहस्रयोजने वदनवाणि ओम नमः सुरद्रिभ्यो ये दिव्यं येषां वर्षं श्रुतिभ्यो दश दशप्राज दश दक्षिणा दश पदे च दश वदे च दश वरदातिभ्यो नमः तेन मृडयन्तो तेयं देशमो यच्छो दिष्टातं विषं रम्यजदा ओम नमः सुरद्रिभ्यो ये अन्तरिक्षे येषां वाता तेभ्यो दश प्राज दश दक्षिणा दश पदे च दश वदे च दश वरदातिभ्यो नमः तेन मृडयन्तो तेयं देशमो यच्छो दिष्टातं विषं रम्यजदा ओम नमः सुरद्रिभ्यो ये पृथिव्यां येषां मनमिषा तेभ्यो दश प्राज दश दक्षिणा दश पदे च दश वदे च दश वरदातिभ्यो नमः तेन मृडयन्तो तेयं देशमो यच्छो दिष्टातं विषं रम्यजदा ओम भोर्भवसा चक्षुष च उष्णा च वगलः च भूमा च राष्ट्रा च बिभत्सा च वैशन्ताय च शार्दुगा च ओम यो रुद्र अग्नयो यो रुद्र अग्नयो यो रुद्र ओम यो रुद्र अग्न अप्सुषु यो वनस्पतिषु यो रुद्र विष्णुना विविश तस्मै रुद्रः नमो असि दिवा महागणपत भगवान स्म कलश भगवान स्त्रवण पारचन मद महागणमिषि अमी कावलसन महागणपति कुमार श्रेय सरस्वती लक्ष्मी कुमार प्रजापति ब्राह्मणी कलशित ब्रह्मचातुर्विधि श्रेय सानुचर रथपतिनाथ सानुचर रथपति नारायण फाल्गुनी शक्ति चक्र क्रिया गोविंदा दुर्गा त्रुमक वर्ण जगन पुरुष अग्नि शातादि पितृगणे देवता पितृगणया त्रयमय यमन सारने देवता हमारा रचना रचना यमन यम रचना बाट युजन वाटुक छु अथ वाटकस त्रावन सारने पांग कतरहन कतरहन काल रात्रे दहर रात्रे राग्न रात्रे शिवरात्रे त्रिपूर्वे देवी पत्र वाड़कनाथ अग्नि बोधबल दक्षिणे अग्नि वेतारत्न देव होगात के पश्चिम स्थान क्षेत्र बाला वायव्य मंगल राजा वत्रे योग्न परिबा ईशान विशेषण वरे जयसना पाताले तेजाय मजी चंडा समाज शिवरात्रि यह जदा विष्णु पंचात अभयंकरी देवी क्षमंकरी सरात्म यह राष्ट्रपति ओम को बार एक विंशति स्नानं परिकल्पयामि पंचदश स्नानं परिकल्पयामि नमः। वयमारा गोपी साइन पतस पे त्रावण इथे पर पार छान छान बे। یہِ گوٚو دیوتاہن وۄنۍ طرفن دیُن، گوٚو بھگوان سانہِ پتہٕ چھِ 5 قطرہن قطرہن ترٛاوٕنۍ۔ ویشدیوا سگتا شنتا اِمم ہوم یدم پرِشدت برہما ترٛپتام وِشنو ترٛپتام رُدرا ترٛپتام پرجاپتی ترٛپتام دیوا ترٛپتام أتھۍ پٮ۪ٹھ بھگوانس پٮ۪ٹھ یہِ ترٛاوان، دپان چھِ گژھِ پرُن ترٛپن تام ترٛپن تام ترٛپتام ترٛپتام چھندام سے ترٛپتام ویدا ترٛپتام رِشیا ترٛپتام تپودنا ترٛپتام آچارya ترٛپتام گندروا اپسرسا پتا آچارya ترٛپتام سمسرا ترٛپتام سایوا ترٛپتام دیوا ترٛپتام اپسرسا ترٛپتام دیوا نوگا ترٛپتام ناگا ترٛپتام ساگرا پروتا ترٛپتام سردا ترٛپتام منشا ترٛپتام یکشا ترٛپتام رक्षांसि ترٛپتام رक्षांसि पिशाचा त्रिपितां वसुपर्णा त्रिपितां भूतानि त्रिपितां पशवा वनस्पत्या औषधया त्रिपितां वनस्पत्या त्रिपितां भूतग्रामा शत्रुविदा त्रिपितां असुरा त्रिपितां क्रूरा त्रिपितां सर्वा त्रिपितां जमुगा खगा त्रिपितां खगात्रिपितां विदाधरा त्रिपितां जलाधरा त्रिपितां जलाधरा त्रिपितां पापधर्मरदा सर्वे देवा त्रिपितां सर्वे ग्रहा त्रिपितां यम त्रिपितां धर्मराजा त्रिपितां मृत्यु त्रिपितां अंधका त्रिपितां व्यवसा त्रिपितां काला सर्वप्राणहरा त्रिपितां महदम्बरा त्रिपितां नीला त्रिपितां प्रधना त्रिपितां परमेश्वर प्रकोदरा त्रिपितां भीमा त्रिपितां चतुरात्मन चतुर्गोप्ता त्रिपितां पाशता त्रिपितां कृतांता त्रिपितां त्रिपितः। करियो महाराज वۄنۍ نٹھو دۄیو منٛز یِوان یہِ، رٔٹِو کاولہِ ہن اَتھس منٛز، ترٛٲیِو اَسہِ سانہِ پۄتَس پٮ۪ٹھ پانَس کُن پوٗنۍ ترٛاوُن پان رَچھان رَچھان یِتھَے پٲٹھۍ۔ ایکا منجلم دیوا دہت سنکادیا ہرندے پیترِ سترِپِکمجنم اگنِشپومانا پنچجنا پُرایدا تमे مہے महागम सनका त्रिपितां त्रिपितां सनंदना त्रिपितां त्रिपितां सनातना त्रिपितां संत कुमारा त्रिपितां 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 कपिला त्रिपितां त्रिपितां वसुरा त्रिपितां त्रिपितां ऊडा त्रिपितां त्रिपितां पशुका त्रिपितां पंचशिखा त्रिपितां पंचशिखा त्रिपितां त्रिपितां ऊडा पंचशिखा त्रिपितां मरीचे त्रिपितां त्रिपितां अत्रे त्रिपितां त्रिपितां अंगिरा त्रिपितां त्रिपितां पुलसा त्रिपितां त्रिपितां पुलहा त्रिपितां त्रिपितां क्रतो त्रिपितां त्रिपितां प्रजिता त्रिपितां त्रिपितां भृगो त्रिपितां वसिष्ठा त्रिपितां त्रिपितां नहरदा त्रिपितां त्रिपितः। کٔرتو مہراز کھووُر کُن یون ہن تہٕ ترٛٲیتو یِتھَے پٲٹھۍ اَتہِ سَنہٕ پَتَس پٮ۪ٹھ پان رَچھان۔ شاباش، کھووُر کُن یون کٔرِتھ دٔچھنہِ سایڈٕ گژھِ پوٗنۍ پیوٚن نٮ۪ٹھٕ کِنۍ ترٛاوُن أتھی أتھۍ سَنہٕ پَتَس پٮ۪ٹھ۔ اُشنت سا ہوا مہا سمیتی مُشن شنتا وہ پیترن ہవిషే అతవి ఆహారంతి పితృ శత్రిపికమజ్న అగ్నిషే పౌమాన పంచజనా పురయిత తన్వే మహే మహాగమ సనకా త్రిపితాం త్రిపితాం గణప कैवाषणा सदाय सदा प्यत्रन तर्पण सुदानमा त्रिपितां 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 सोमा सुदाय सुदारमा त्रिपितां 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 यमा सुदाय सुदारमा त्रिपितां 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 अरिमा सुदाय सुदारमा त्रिपितां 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 अग्निष्ठा सुदाय सुदारमा त्रिपितां त्रिपितां बरिषदा सुदाय सुदारमा त्रिपितां त्रिपितां भीष्मता सुदाय सुदारमा त्रिपितां सुकालिना सुदाय सुदारमा त्रिपितां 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 सोमपा सुदाय सुदारमा त्रिपितां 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 अजुपा सुदाय सुदारमा त्रिपितां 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 वसवा सुदाय सुदारमा त्रिपितां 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 रुद्रा सुदाय सुदारमा त्रिपितां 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 अजिता सुदाय सुदारमा त्रिपितां त्रिपितां देवता पितृभ्यश्च महायोगी वचनमा सदा साचनेति मम तस्य प्रमाजितावज अश्वजमासे कृष्णा तस्य प्रमाजितावजते फाल्गुन मासे कृष्णापक्षे महापर्वणिः महापरन्द्रवारा सरानता ओमकुवारा सरानता पिता महाप्रपिता महाव्रतप्रपिता महा सुदा नमा त्रिपिता त्रिपिता महता पिता मही प्रपिता मही रुद्रमता मही सुदा नमा त्रिपिता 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 माता मह प्रमाता मह व्रतप्रमाता मह सुदा नमा त्रिपिता त्रिपिता माता मही प्रमाता मही व्रतमाता सुदा नमा मातृपक्षात् ये चन्ने पत्रपगजा घोरशुर्वन्तरं ये कुलसमुदाय यः प्रेता बहुमापन्ना ये चन्ने श्राद्धवर्जिता जलदहनेन ते संलग्न समस्त माता पितृभ्यो आचते पितृ हिमपानं सदा क्षीरपानं सदा मधुपानं सदा तिलोदकं सदा उदकतर्पणं सदा हिमं हिमं रडतं राज कार सदक्षुर योन्हन बे त्रयो भगवानस पे बे पाहन इथे पठ दक्षिण कुन योन करे वसंताय नमः ग्रीष्माय नमः वर्षभ्यो नमः शरदे नमः हेमंताय नमः शिशिराय नमः षड्भ्यो नमः ओम नमो देव्या बे करियो नठ मज योन हन त्रयो भगवानस पे पान रछन पानस कुन वन जबान सी स्वाहा ऋषिव्या करतो वन बे खोबर कुन योन हन त्रयो महाराज दक्षिण साइड पून अथन पत्तस पे जबान सत परान सदा पितृभ्यः करतो महाराज दक्षिण बे योन हन त्रयो भगवान पे पान रचना आ ब्रह्म ब्रह्म पर्यंत ब्रह्माणम सवचन जगत रक्त त्रवित एवं वन तुलियो महाराज अन्न यस बाल्टन तुम वारियाहन चीज़ रलवित पून ओसु थोमुत अम बगैर अन्न तो पान कावल हना अख सह त्रो तमिस भगवानस पे कन। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बन्धुनां मृत्योर्मोक्षं शिवरात्रि देवताभ्यां मंत्र गोडकम परिकल्पयामि नमः। वन गो खोरिस अथस मंजस तमुल फल हना अख रटन ज़ालिस मज पोश बर्ग हना तो अत तमुल फलिस पे कन त्रावन पान कतरा हना तो अमिस यस जन सानि पतल अतन छु हुमन सारने देवताहन कुन नजर हन दिन अमिस सानि पत पेठ किनथ यह अथान फिरनावन तो खोर फेक पेठ करन कम यह तमुल तो पोन दिन पथ कुन दरित यस जन पोश अथस मज तो यह गो दशने अथ सत रटुन पत गयस मुश्कान हेन गो नेरमालस मज त्रावन आलत कड़ित। शाबाश। अम पत महरा गो कम कर यह अथ साफ कर पत गो। بھگوان سا سۄنہِ پۄتلِس کُن یہِ اَتھٕ لاگُن، گوٚو نیترٕ سُپرشن کَرُن ترٛیٚیہِ لَٹہِ۔ मृडात्वम् अस्माभ्यं रुद्र तदस्तु हुतं तव पशूना अस्माकं मा हिंसीद अस्मात् असद्भुतं। शिवरात्रि यागजुताव नेत्र सुपर्शं परिग्रहणामि नमः। आसनाय नमः। وۄنۍ مہرا گوٚو اَمہِ چِلمچی منٛزٕ یہِ سۄنہِ پۄتُل نٮ۪بر کَڑُن۔ چِلمچی گٔے یِکُن پَہن تھاوٕنۍ پانَس دٔچھُن کُن ہیوٗ رَژھِ ہٮ۪نا بالٹیٖنَس نِش۔ اَتٮ۪ن گوٚو پانَس برونٛٹھ کَنۍ اَکھ تھال تھاوُن، اَتھ منٛز گٔے پوشہِ ورگہنا ترٛاوٕنۍ، اَتھ پوشَس پٮ۪ٹھ کَنٮ۪تھ گوٚو یہِ سۄنہِ پۄتُل تھاوُن۔ یا یِتھ پٲٹھۍ زَن پَنٕنۍ ریٖتی تۄہہِ آسہِ، ییٚتٮ۪ن تۄہہِ یہِ اَتٮ۪ن برونٛٹھ کَنۍ پَتھر کَنۍ تھاوان ٲسِو سۄنہِ پۄتُل۔ مگر جان گوٚو کہِ اگر اَتھ کینٛہہ آسنہٕ تھاوو گۄڈٕنٮ۪تھ، پَتہٕ ترٛاوہوس پوشہِ ورگہنا، پَتہٕ تھاوہون اَتھ پٮ۪ٹھ، پَتہٕ لاگو أمِس کۄنٛگہٕ ٹیٚکۍ رَژھِ ہٮ۪نا، پَتہٕ ترٛاوہوس پوشہِ ورگہنا برگہنا۔ ॐ आसनाय नमः، सिंहासनाय नमः، प्रेतासनाय नमः، पद्मासनाय नमः، वृषभासनाय नमः، विचित्रवाहनाय नमः، विचित्रवाहासनाय नमः नमः۔ وۄنۍ گوٚو پوشہِ برگہنا برگہنا سارنٕے دیوتاہن کُن بیٚیہِ ترٛاوٕنۍ، اَتھ سانہِ پۄتلِس پٮ۪ٹھ تہِ گٔے پوشہِ ہن ترٛاوٕنۍ۔ ओम रथे चेषु वृषभ त्रावण पोष वर्गान वर्गान रथे चेषु वृषभ सेवा जय वा देवा पर्जन्य वरुण शेषमे इंद्रम्या देवी सभा जय जानासी या मागा संवर्त सा संवेदना या हस्तेने दिपेने या हिरेने कोश पुरुषी छंदा इंद्रम्या देवी सभा जय जान सिय मागा संवर्त सा संवेदना हस्मे व्याघ्र उत्तया प्रदा कोतिर शराघ्न ब्रह्मणे सूर्य इंद्रम्या देवी सभा जय जानासी या मागा संवर्त सा संवेद या राजन्य द्वंद्व भवाया तमस्य ग्रंथे पुरुष इंद्रम्या या देवी सभा जय जहानासी मागात संवर्चा सह संविधान। वह मारा गो पोश बरगहन बरगहन अमिस सनि पतस पे त्रावन हुमन देवताहन कुन त जन यम वटकुड़ आज अतन अमिस कुन पोश बरगहना बरगहना तो सनि पतस पे पोशान त्रावन करन शुरू। ओम आदीनामगदं दिव्यं वादीनां मूलक्रन्तनम् उपद्रवाणां धरणं महादेवम् उपास्महे। त्रावन मारा पोषण। ओम हिमनापारं ते परम अवेदेशो याद सदृशे सतुतिर्ब्रह्मादीनामपि तद् वासना त्वयि गिरः अथा वाचा सर्वा समतिपर्नामवतिगृह्णन् ममापेश सतोत्रे हरनिरपवादाः परिकरः अतीतापन्थानं तव चिमन्मनसयोर्रतद्व्यावृत्याहयं चकितमदाहते श्रुतिरपि सकशस्तोतया कतिविधगुणाः कशि विषयः पदे त्वरेव चिह्ने पतितनमनः कशि नमुचः मदोस्फीता वाचा परममृतं निर्मितिवत सतव ब्रह्मन् किं वागपि गुरुर्विस्मये पदम् मम ते दामहनिं गुणकथन पुनेन भवतः पुनामि तीर्थेऽस्मिन् पुरमथन भोदेर्व्यवसितः। त्रावण पोषण तव ऐश्वर्यं यः जगद उदय रक्षा प्रलयकृत् त्रयैवातो व्यहतं तिस्रशगुण भिन्नासु तनुषु अभव्यानामस्मिन् वरधरं नियामुरमने विहन्तुं क्रोशे विदधतये हरिके जडधिया किमेहा किं काया स खलु किमुपहया त्रिभुवनं किमाधारो धाता सृजति किमुपहदानमिति च अतर्केश्वर्यतो यनवस दोहतो हतधियः कुतर कोहयं काचिन्मुखरयत् मोहाय जगतामजन्मानो लोका किमभयभवन्तोऽपि जगताम् अदेशातरं किं भवविधिरनद्रति भवति अनेशो वा कुर्याद् भुवनजन नेकाः परिकरो यतो मन्दस्त्वं प्रीतिमर्वतीमपि। शमशेरत इमे त्रयेशाख्यं योगाः पशुपतिमतं वैष्णवमिति प्रवीण्ये प्रस्थाने परमिदमदः पथमिति च रुचिना वैचित्रादृजुकुलनः पथजुषां द्रनामेको गम्यतमसि सहमर्णव इव महोक्षखट् वाहगं परशरजनं भस्मफणिना कपालं च ध्येया तव वरदतन्त्रोपकरणं सुरातां तां हृदिं ददति भवद्ब्रो प्रणिहितं न हि स्वात्मारामं विषयमृतृष्णा भ्रमयते ध्रुवं कचित् सर्वं सकलं रहतो ध्रुवम् इदं परो द्रव्याद्रव्य जगति गतेव्यस्य विषये समतेऽपि तस्मिन् पुरमथनतः इव शतवञ्जवहे मे त्वां न खलु न तृष्णामुखरत तव ईश्वरीयं यत् नाद्यत् उपविरिञ्चो हरिरदः परिच्छेक्तुं यः तावन् लहस्कन्दवपुष ततो बखदेशदा परगुर्घ्रनभ्यां गिरिशया स्वयं तथे ताभ्यां तव किमनवृक्तिर्न फलति अयतनादासहजतृभवन् अवहिरव्यतिकरं दशाशो यदा बहो न व्रतरन् कण्डो परवशान् शिरापद्म श्रेणिरच नाम्बरो भले सुधराया तद्भक्ते त्रिपुरः वेद्मोजितमिदमे अमोषेद सेवा समधिगत सहरं भुजवनमे बलात्कहल सेहपे तदधिवस् तव विक्रमयतः अलभ्यः तहले प्यलसि चलतः प्रतिष्ठात यः ध्रुवमुपुचितमयति खल यथ बृहदं श्रोत्रं न वरदपद्मचरपि सचे अतचक्रे वाहनाः परिजन विधेय त्रिभुवन न तच्चित्रं तस्मिन् वरिवस्तरेतं चरणयोर्नकशापुनन्ते भवति सहते वनति अकाण्ड ब्रह्माण्ड क्षयचकित् देवासुरकृपा विधीयश सेदत्रिनयन विषम संवृतवत सकलमाशः कण्ठे तव न कुर्तेन श्रियमः विकार अपि शिलाज्ञं भुवन भङ्ग व्यसनिनः असिद्धार्थ न हि क्वचिदपि सदेवासुर नरे निवर्तन्ते निहितं जगति जयन शिविशिखः सपश्यनि सहदामितरसुर सहदारणमुभ समरा समरत गात्मानय वशुषिपचाप भवः महीपाद गाता व्रजति सहसंशय पदमे पदमे विष्णु ब्रह्मे भुज पर घर गणाग्र गणमह महोर देवदस थमया जन व्रत जट जत टटा जगद्रक्ष यै तम नट शिनन वहमैव विभूता वियद व्यापि तारा गण गुणित बेनोदम रुचिः प्रवाहो रहम्या प्रशत लघुदृष्णाशिर शितेः जगदेव कारं जलदिवलयं तेन कृतमेतेन हिव अनेय। स्नेहं धृतमयं देवीं तव वपुः रथाक्षोणि यहन्तः शतधृतिरगेन्द्र रथो रथाङ्गे रथ चरण पहनेश इति दक्षोचे कोहयं त्रिपुरतृणमडम्बरविधिर्विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रधियः हरेशेष असद्रं कमलबलमहदाय पदयोर्यजे कोणे तस्मिन् जमुदहरणे त्रिकमलं गतो वक्षो दृगाः परिणतिमसौ चक्रवशात्रयानहं शहयै त्रिपुरहर जगर्त जगतां कृतव शुभद जाग्रतमसि फलयोगे मतहं कर्म दशदं फलति पुरुषहरधनमृते अत त्वं स प्रेक्षे क्रतुष फलदहन भुवमेषु तव श्रद दृढपरिकरः कर्म सुजनः क्रिया दक्ष दक्षः क्रतुपतिर्देश तनुव्रतः मृषेणः तेजं शरणद सदशासु गणः क्रतु ब्रह्मशस्तहतः क्रतुफलविदहन व्यस्निनः ध्रुवं करतु सहदा विदुरमभिचहराहि मखः प्रजानाथं नहत प्रसवमभिकं स्वां दुहितरमेह गतं रोहित भूतामृतमय समृष शिवपुषादनुष्पाणि यः तं दिवमपि सपद्राग्रत् मम मेहत्रसन्तं देहदपि मृगः व्यादर्भसः लसलवन्य शमसहद्रतधनुषिमहनायत्र अतः पुरः पलशं दृष्णः पुरमथन पुष्पायुत् अपि यदित्रैण देवी यमुनिरत देहात् घटनादवतिहत महदावत भरद्मुगदाय तया श्मशानेश क्रीडा स्मर हर पिशाच चरः चितापस्म लेपस्रगपिनकरोटे करः मङ्गलं शीलं तव भवतु नमैवमखिलं तथापि स्मर त्राणां वरद परमं मङ्गल अशीमना प्रेत चेते सविधमभिधाया मरुता प्रहर्षधर महना प्रमद सलिल संज्ञ दृश्य यदा लोक्य लहदं हृदय वनमजम्रमये ददचन्दस्तहतं किमपि यमनः किल भवः त्वमर्कशतं सोमः त्वमसि पवनः तमुद्वहः त्वमापसं व्यहमः त्वमुदर निरात्मा त्वम् इति च परिच्छिन्नम् एवं तय परिणतः बिभ्रतु गिरमेन विद्मतस्तहतं वयमिह तुयन्तं न भवसि त्रियमति शद्रबृहते त्रिभुवनमथ त्रीण सुरानकाराद वरणात् बिरभिदधतेन विकृतिः तुरीयमते धाम ध्वनिबिरवृन्दानुम समस्तव्यस्तं त्वां शरणदग्रणदोर्मि पदहं भव सर्वरुदरः पशुपदे रथः ग्रहसः महां तथा मे शाहना। विते यद् वेदः नाष्टकम् इदमे अमुषिमिन प्रेते कमे प्रवे चरिते देवा श्रुतिरपि प्रियाय स्मै ताम्ने प्रणेहित नमः शस्मि भवेत्। ॐ वपुषप्रादुरे बहवात् अनमिदं इदमे जनमन पुरः पुराधेन वाह क्वचिदपि भवन्तां प्रण तव नमन मुखद सम्प्रेतितनरः अगेरेप्यन तिमान् महेशख्यन् तहव्यम तथयेदम अपराधद्वयम् अपि महेशख्यन् तहव्यम तथयेदम अपराधद्वयम् अपि नमो निदिशठाय प्रियदेवद विषेठाय च नमः नमः क्षदेष्ठाय स्मरे हरे महेशाय च नमः नमः वरेशेष्ठाय त्रिनयन यवेशाय च नमः नमः सर्वस्मै ते तथेदमेद सर्वाय च नमः। बोलरस्य विष्णुपदो भवाय नमो नमः। प्रबलतम तथम हरे हराय नमो नमः। जनसुखकृते सदोदृक्तौ मृडाय नमो नमः। प्रमादपदे गुणे शिवाय नमो नमः। त्रावणिथपट्पोषान् मुखमाकलिनिर्गतेन सतोत्रेण केलिश हरे न हर प्रियेण कण्ठजितेन पडितेन समहितेन सुप्रेणुतः भवति बोधपतेर्महेश इति शिवामये पूजाश्रमसङ्गतपाद्यो अर्पिता तेन मे देवेश प्रीतां च सदाशिव। तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो। एककालं द्विकालं वा त्रिकालं यः पठे सर्वपापः विनिर्मुक्ता शिवलोके महे इति शिवामणे पूजाश्रमसङ्गतपाद्यो अर्पिता तेन मे देवा प्रीतां च सदाशिव। भगवती समस्य शिवरात्रि समस्य शिवरात्रि यः जुताभ्यः च मञ्चहं शापन्मन ग्रहणामि नमः मानः मानः महन्त मानो महन्त मत मानो अर्वक मान वसंत वत मान वसंत मानः वति पितर वत मातर मान प्रिय तनोर शिवरात्रि यः ज्योताभ्यः अनुलेपनं परग त्रयसार्न कुन पोष बर्गहना बर्गना कामकमेश्वरानुलेपनं परिकल्पयामि नमः। बे पोषण मारा एमसी भगवान स्मरणकंत्र मानः स्तोके तनय मत्र स्वपद पोष बर्गन मानः स्तोके तनय मानो आयो मानो गोश मानो अशेश्वर वीरन मानव रुद्र भौमित्र वजीर हविष्मता सदा सीता हवहमहे युवा सुवासा परिवेशागतवर्षिण भवति तमधीरसा कवया उनयन्ति साधो मनसाद शिवरात्रि देवता व्यवस्थां परिकल्पयामि नमः। त्रयत पोषण त्रयत ब्राह्मण मन वाटको बाहिर बस बाहिर सार्न त्रय पोष बर्गन बनाउनु वस्त्रं परिकल्पयामि नमः। वेद मरायं चित्रवन सैनपद पोष बर्गन वपोते the पशुपामि वाकनं रासा पेत्रम शमर यज्ञोपवीतं परमं पवित्रं प्रजापतिर सहजं पुरसायुषमग्रं पदमान्तु शोभनं यज्ञोपवीतं बलं स यज्ञोपवीतम् अस्य यज्ञसदा उपेतेन ओमन समस्य शिवरात्रि देवताभ्यः यज्ञोपवीतं परिकल्पयामि। त्रावण सार्न कुन पोषण सम्प्रकल्पयामि। त्रय मारा क्वाङ्ग टेकेर छैन हातमा। साने पत्तस लाग कुन त्रै टेकले छैन मगर कोंगट्यो आरे ते घोघना मत परशगनम खेद वेदा समनमस्मि मे अस्तु मृडाचनो अदे च ब्रहि देवादा च ना शर्म यश निर्बाहु गन्धदारं दुरादृशं नित्य पशा करिष्ण सर्वाभूतानाथ हमेव भगवति भवादि वा शर्वादि वा रुद्रादि वसुदेव अगुरादि वा भीमादि मद सदाशिव परस परमेश्वर समार्पणं कंद त्रय मरावत कलशस कुन टेकरे छन सेन्द्र टेकरे छन रचन कलशस कुन कलशी महागणपति समार्पणं परं समार्पणं गंदोन बा महागणपति कुमार श्री सरस्वती लक्ष्मी विश्वकर्मणे द्वार जताभ्य प्रजापति ब्राह्मणे कलश जताभ्य ब्रह्मण चातुर्वेदेश्वर सानुचराय रथपति नारायण फाल्गुनी शक्ति सैन क्रियासन गोविंदा दुर्गा त्र्यम्बका वर्ण यज्ञ पुरुष अग्नि शांतादिव्या पितृज्ञ त्रय मरावत सार्ने कुन टेकरे छन रचन अजन वाटको राजा सार्ने कुन टेकरे छन त्र कालरात्रे तालरात्रे राग्नरात्रे शिवरात्रे त्रय रचना रचना सार्ने कुन तालरात्रे राग्नरात्रे शिवरात्रे पूर्वी देवी पत्र वाटकोना छ अग्नि बोत बलि दक्षिणे अग्नि वेताल राजा नन्दते बहुखात केशर पश्चिम स्थानं क्षेत्रपाल वायव्य मंगल राजा वत्र योगन बलि ईशान्य जयसेना वज्र जयसेना पाताली तेजाय मदे चंडा समस शिवरात्रि यागजता विष्णु पंचायतन अभ्यंकरे देवी खेमसृगात्मनि हराषधिपति अमुकबार समाल बनम गन्धो नमा लोक सार्ने टेकरे छान छान सार्ने लागुन छन अतन डुलजे छ वारे छ वाटको बाहिर छु यमन सार्ने लागुन टेकरे छान छान क्षेत्र पालनको टेक समार्पणं गन्धो नमा गन्धलेपनं निवारयथ गन्धले त्रयमरा अस्तस्मै पारा छन त्रियो अर्घहन पोषण त्रयमरा बे अथ मारा साने पत्तस पर अवोचम नमो अस्मा अवश्य भाषणवन्तु नो हव्यं रुद्रा मरुत्वान् तनु मित्रा वरुण मामाहन्तम् अदिति छन्दो पृथिवीवत् पुष्पवती प्रसोमति फलिनिरे फलावता अश्व एव सजिद विरोध पहार यष्णव त्रयमरा एमसी भगवान् अस्मन् साने पत्तस पर भगवति भवादिवा शर्वादिवा रुद्रा पुष्पदिवा गुरादिवा भीमादिवा उमादिवा सदाशिव पहारस्थ परमेश्वर अर्घं नमा पुष्पम नमा त्रयमरा कलशस्कुन पोष वर्गान वर्गान अर्घहन पोषण कलशी महागणपति कुमाराय श्रिय सरत्रवण कलशस्कुन अर्घहन पोषण महागणपति कुमाराय श्रिय सरस्वती लक्ष्मी विश्वकर्मण्य द्वारजदाभ्य प्रजापति ब्रह्मण्य कलशजोदा ब्रह्मा विष्णु विष्णु चातुर्वेदेश्वर सानचल रथपतिना फाल्गुनी शक्ति चक्रिणी क्रियास्त्र गोविंदा दुर्गा त्र्यम्बका वर्ण यज्ञ पुरुष अग्नि शांतादिव्य पितृगण यागजताभ्य त्रय महाराज वंग हुमन कालरात्रे तारत्रा नटस्मन शाबर वाटको राजस्कुन कालरात्रे तहरात्रे राग्ञरात्रे शिवरात्रे शिवरात्रे पूर्वी देवी पत्र वाटकोना वाटको नाथाय अग्नि भूत बलिव्या त्रय सार्ने पोष वर्गहन वर्गन भूत बलिव्या दक्षिणे अग्नि वेताल राजा नन्दते बहुखात केशर वायव्य मंगल नन्दते बहुखात केशर पश्चिम स्थान क्षेत्रपाल वायव्य मंगल राजाय वनवत्र योग्नि बलिव्या ईशान्य जयसेना वरदे जयसेना पातले तेजाय मदे चंडाय समस्त शिवरात्रि आगजता वैष्णव पंचायतन जता अभ्यंकरे देवी खिमस्कात्मनि हराषधिपति ओम कुमार अर्घं नमः पुष्पम नमः त्रवस अर्घहन पोषण सार्ने खमन डोलजन गज ब्रोंठ कन त्रावन अर्घहन पोषण वछु महाराज थोत तुल्यो दुपहान अथस मन खोर गज घंटा वाइन आलन दुपहान वे भगवानस दुर्वैश्य दुर्वा दुर्वन्तं यो अस्मिन् दुर्वते त्वं दुर्वयं वयं दुर्वा अस्माकं च दुर्वा देवानामसि वहनेतमं सस्नेतमं पव्रतमं इष्टतमं देवहुतमं विष्णु क्रमोऽसि अहृतमसि हविर्दानदाम महान्मित्र सदा चक्षा प्रेखा वरदा वाति अवास्वस्ता दोप्यन्तो गायत्र छन्दसा अङ्गिरसा रुद्रसा दोप्यन्त्र शुभिना छन्दसा अङ्गिरस आदित्यसा दोप्यन्तो जागतिना छन्दसा अङ्गिरसा विश्वता दिवा वैशाण दोप्यन्तो अनुशिबिना छन्दसा अङ्गिरसा दोप्यन्तो वर्णसा दोप्यन्तो विष्णुसा दोप्यन्तं दास ब्रह्माजता सजमा फाल्गुन महाशेष कृष्णापके महापर्व त्रयोदश फाल्गुन मास क्रम से महापर्व हम शरणता समस्त शिवरात्रि देवताभ्यः धूपं परिकल्पयामि नमः। ते तमारा पथ दुभान तुलिवा रतन दिभान अथस्म आलने भगवान से घंटा शब्दहन शब्दहन देवन खोर आसित घंटा दक्षिणास्म रतन देव रटन आलनावन भगवान सारने देवताहन तेजो शेषग्रमशे ज्योतिषधामाशे प्रियं देवानाम् अनादृशं देवानं देवाताभ्यो देवताभ्यो ग्रहणां यज्ञभ्यो स यज्ञभ्यो ग्रहणामि स यज्ञभ्यो ग्रहणं तस्य ब्रह्माजतावशित फाल्गुन मास कृष्णापक्षे महापर्वणि अमुकुवारा शरणतां समस्त शिवरात्रि देवताभ्यः रत्नदीपं रत्नदीपं परिकल्पयामि नमः। तुलि महरा कोफोरहान आलनय भगवानस ओंकार पोर गौर। हरं करणावतारं संसारसारं पुटचन्द्रहारं सदारं मन्त्रं हृदयारविन्दे भवं भवानी स्मृता सम्रमादितावतेत्। फाल्गुन मासे कृष्णापकेशे महापनं कुजतां कुवारा शरणता समस्त शिवरात्रि देवताभ्यः कर्पूरदीपं परिकल्पयामि नमः। रट्यू वۄنۍ سٲری پوشہٕ برگہن اَتھس منٛز۔ اگر تۄہہِ درب اَتٮ۪ن چھُو دربہِ ہُرِ ہن تہِ رٔٹِو اَتھس منٛز، پوش ہن تہِ رٔٹِو۔ یُس زَن اَتٮ۪ن سورُے پریوار چھُ یِمن گژھِ سارنٕے پوش برگہن دِنۍ، روزن کھڑا، شنٛکھ شبدہنا دِوان، شنٛکھ شبدہنا دِنۍ، اَمہِ پتہٕ گھنٹا شبدہن دِنۍ تہٕ بھگوانس کرُن ژامر۔ ओमति भीषण कटु भाषण यम गहन पटल कृत धन पर पीडन मरण घम समय उमया सहमम चेतशयमेष सन शिव कर शिव जय शंकर हर में हर दुरे तम अच दुरे नहीं चटलेन्द्र रेप जय दल ते पवे कर खास काट जल पेद खल गर अन चल दे शिवया मम चेत शेखर सन शिव कर शिव जय शंकर हर में हर दूरे तम भव जन सुर रंजन खल जन पुर हन धन जा थक मदना कर विज थक भगवन गिरिजा वर करुणा कर परमेश्वर भय हन शिव कर शिव जय शंकर हर में हर दुरे तम शकर सन कृत शासन चतुराः सम विषय कलवे ग्रह भव दुर ग्रह रेप दुर बाल समय द्विज त्रयवनता शिशुधरकं पितर हृदय शिव कर शिव जय शंकर हर में हर दुरे तम भव भव वेदाम पर शम दयता मज ममता भर कलक्षे कृत हृदय हम कुर्म निज चरणा जन निरतम भव सततम शिव कर शिव जय शंकर हर में हर दुरे हम व्याप्ता चर चर भाव विशेषम चिन्म एकम अनंतम अनाधिम भैरव नाथम अनाथ शरण्यम तने मय चेत दया देव देह तन मह्यम एतद् शेषम एद निबाति मम तद अनुग्रह चाहतम च महेश सदैव मम महासात्ममयं मम तेन समस्तम सात्मनि विश्वगते तय नाथे तेन न समसृत। हे शंकर सेवन चिंतन दि रभीषण भैरव शक्तिमय स्मेधं भवन मय हृदय मित्र मृदय मातक कर्म पेश चन महतन तवे में प्रदत सच विबोधमरे चे प्रक्षित विशिव पदार्थ सत तह भाव परमृत निर्भर पूर्ण महात्मा निर्वृत में मानस गोचर में यद वकलेश दशातन पवेदात्रेनाथ तदैव मम तद्भेद तोत्र परमृत वृषिहृदय शंकर सतम इदम व्रतदान सनान तपोभव तापविन श्वेतावक शास्त्र परमृत तसिदत चेतसिनिर्वृत रहनत गायत रेषद गम समविदयम भैरवनाथ त्वां प्रियमाप्य सुदर्शन एकम दुर्लभ मन जन समयज्ञ भगवती भादेव शिवरात्रि देवताभ्याश्चाम्रं परिकल्प त्रय महाराज संयुपत्तस पे पोश बरगाना कलशस पे पोश बरगाना यह जन वटकोर आज सारनी पे पोश बरगाना बरगाना त्रावन समस्य शिवरात्रि यादाभ्याचाम्रं परिकल्पयामि नमः। ब्याक पोषण त्रयो कांडा कांडा पर हंदे पुरुषा पुरुषा द्रव्य प्रथम समस्य शिवरात्रि छत्रम पर त्रय मरा ब्याक पोषण बे अचान आलनावन अगर अतन अन छु सु अन हयो मन देवताहन कुन सारनी कुन हयो अनहन पत वुछुन पानस कुन बूट तन देवहतम अगर अन आसना अतन तेल गो अथान आलनावन भगवानस कुन पत वुछुन पानस अथस बूट तन देवता पुरसा पश्यमे शतं जीवे मे शतम शृणयतां शतमृता अधीनाशा शरदा शतवा समस्य शिवरात्रि आदर्शं परिकल्पयामि ऋट मारादर्शन अस्मद् अर्घफलना खौर्यास्य कौल्यहन त्रयोदश निर्मालस्मन् पारचन रचन एताभ्यो देवताभ्यो दोपदीप संकल्पात् शिथिरस्तो पूर्णमाता दीपो नमः एताभ्यो देवताभ्यो त्रयोपात्म पोषण पटकन त्रयो पोष बरगाना आत्मारा सानि पत्र पटकन पोष बरगाना बे युस नोट चोर युस अतन थोमुत यमन पे पोष बरगाना बरगाना एताभ्यो देवताभ्यो वा सोनमा नमस्कार कर मारा साने देवताहन कुन एतासां शिवरात्रि देवतान अर्घ्यदानं दर्शन वेदी सर्व परिपूर्णमास्तु वचु वन थोद सारी तुलियो ओम ददहन बे कंदहन कंदहन अत कंदहन रटो सोरे सारी परिवार अखन अखन अथस मन तो यह बावुन होत नचस मन अत सदिस मन त्रावन यह कंदहन बे त्रावन ओम ददहन ईशानं ता वयं त्रावसुगण ओम ददरचना ईशानं ता वयं धनानां धनपति गोमद अशिव पुरे पुष्णं हरण वदन वहीम त्रयो वन सारी कंदहन कंदहन दोनवनी मज गसन त्रावन हिरण्य गर्भा समवर्तताग्रे भूत सिजात पतिरेक आशे सतदारा पृथ्वी धामुते मा कस्मै दिवा हविष्या वेदिहिमा समस्त शिवरात्रि देवताभ्यः मातृ मदपरकं चरम समर्पयामि नमः। वाय महाराज युस जन अतन यह तह तोम्बुल ٲل सुपारि नारजील यह ٲلہن نارجل ہن سُپھارِ ہن یہِ تھٲیِو تومبوٗل اَتھ بھگوانَس برونٛٹھ کَنۍ۔ اگر ماچھ رَچھن سۄ ماچھ رَچھن تہِ تھٲیوُس۔ तांबूलं विविद्रव्ये नारिकेलादिविर्युतं मुखशुद्धिकरं स्वामिन् ग्रहाणा वरदो भव। समस्त शिवरात्रि देवताभ्यः। ताम्बूलम समर्पयामि नमः। वन करो मनस मन भगवान सोर प्रक्रम दहन्तौ पृथिवी पयो जगतः सुदका सर्वतो प्रजापतिनात्मना प्रेणो आरक्तुमात्मा। ओम नमो भैरवीश वटको भैरवः सानु भगवान प्रसीदः। पोषण महारात्रान बे भगवान अमगौरेश्वराय भुवनाः त्रयकारणाय भक्ति प्रियाय भवभे भवाय शर्वाय दोषशमनाय वृषध्वजाय रुद्राय कालदहनाय नमः शिवाय। सर्वेश्वरेति सते बसम सहायने उद्मापति सति जोर्दरेत व्यक्तेश बृहतेश सति चर्मवाससे नवरक्तरागाय नमः तपस ओमकारेण विहीनः नित्यमोदग्नचेतसा तापत्रय अग्नतपतः त्राणं कोर महेश्वर कायपोषण सकतः रोगशोककुलश च पोषण त्रावण भवार्हवनि मग्नः त्राणं कोर महेश राह मदन रोगदशटः क्रोधाग्नि ज्वलतः च लोभमोहादि सकतः त्राणं कोर महेश्वर तृष्णाशङ्खलज्ञानाथ यदवश भव पञ्जरे कृपादादिन जगतः त्राणं कोर महेश्वर अनाथ तम दिशाने मानस त्राणं कोर महेश्वर तुष्टस्य नश जगतः श्रेष्ठ मार्ग जतश च अनाथस्य जगन्नाथ त्राणं कर महेश्वर संसार पाश दृढ संसार पाश दृढ बन्धन पीठतः मोह अंधकार विषमेश निपाततः कामार्दितः भयरागखले क्रतः दिन शमे कुरदया परलोकनाः तेन स्मि महेन्दिपुनस्मिन् राशयस्मि दासोऽस्मि साधु जनतः परिवर जतः दुष्टोऽस्मि दुरः भगतमोऽस्मि गतः त्रपस्मि धर्मो जतस्मि विकुलोऽस्मि कलः च्युतस्मि भाङ्गरतमोऽस्मि भयानकोऽस्मि शङ्का शतः विधिकरः कुलचेतनः रागादिदोषनिकरमुखरे क्रतस्मि सत्या दिशवः च नियमः परिवर जुतस्मि। ओम शंकर नमः नमस्कृतः समयुक्तस्य शिवादिन तेजमा मह्यादहासेन वेदग्नं क्षमतः परमशावाहनं नैव जानामि पूजनं पूजा भागं न जानामि क्षमितां परमश नमस्कारः नमः परं स्वभाव्यहं जाह्नव्यां पाणव्यां शीर्षा चुर्षा देशाद्राश्यां मनुषात् नमस्कारं करोमि नमः। ऋतु अर्घफलनाम बेमरा अस्मन् अर्घफल ऋतु पारचन त्रयो अथस्व अन्नं नमः आजम आजम अजित अजथ संकल्प। देव जंगिनस तुमलस कुन लवि हना पात्र बिना अन्नम संकल्प रुजुमल अद्र भगवान अनहीनम क्रियाहीनम विधिहीनम द्रव्यहीनम मंत्रहीन कर डिबे अर्घ फलेन अथ मन त्रयो अथ पे बे पार छना खोर सत कावल हंड्रन त्रावन अदक्षिण पे पार छना पद वापस त्रावन बे शन्नोति बे रवेश अह शम यह समस्त शिवरात्रि देवताभ्यः देवसारणे देवताहन कुन लवि हना अपोषाण नमः आचमनीयम नमः पुनः शनमियन सन्नव पारचन बेमर अर्घ फलेन पुनः शनोति रवेश शम यह रवेश शम यह रवेश स्मरचन भगवान पुनः शिवरात्रि देवताभ्यः दक्षिणाय जलहरणं रजत निष्करं ददा त्रयो कलशस पोषण ब्याख मर कलशस कुन ओम तत् विष्णु परमं पदम सदा पश्यन्तु सूर्य देवो चक्षुरात्म तद्व्याप्रासुपनिजहग्रवांसा समिते विष्णुर्यात् परमहं त्रयो वटकस पोषण नाथम नाथम त्रिभुवननाथम बोधिसतम त्रिनयनम त्रिशूलधरम उपवीते कृत भोगने मेन्दुकला शेखरम वंदे नमस्कार कर वह महाराज गो यम सेर हन 8 अतन ब्रोह कन लागन होपर किन गसन ژۄچہِ ؤرۍ آسٕنۍ تیار ژۄچہِ ؤرۍ تھاوناوٕنۍ اوٚتن واتنٲوِتھ ژۄچہِ ؤرۍ واتناوٕنۍ بیٚیہِ گوٚو یُس زَن نویٖد پٔویٖد تیار کوٚرمُت چھُ سُہ نویٖد ہن تہِ تھاوٕنۍ اوٚتن واتنٲوِتھ بیٚیہِ گوٚو بیٛاکھ یُس زَن یِمن ڈُلجَن تۄہہِ پنٛنہِ ریٖتی اَنُسار یہِ ترٛاوان چھِو تِم چیٖز تہِ تھاوٕنۍ اوٚتن واتنٲوِتھ یہِ تۄہہِ اَتٮ۪ن پنٛنہِ ریٖتی اَنُسار لگان چھُ تِم چیٖز گژھن سٲری اوٚتن تھاوٕنۍ واتنٲوِتھ ساروی کھۄتہٕ ژۄچہِ ؤرۍ پرٛاپیُن تہٕ بیٚیہِ یِمن ڈُلجَن ہِنٛدِ خٲطرٕ اَنٕنۍ تاریخ اَتٮ۪ن 8 سیرِ لاگنہِ اَتھ پٮ۪ٹھ میٚژ ترٛاوٕنۍ پَتہٕ لاگٕنۍ لٔکرِ رَژھِ ہن اَنُن چھُ سُہ یُس زَن گۄڈنٮ۪تھ سُہ تیار تھوٚومُت چھُ وُشکہٕ تیل توٚمُل نارجیل کھٔزٕر بادام نابد کٲنٛٹہٕ یَتھ منٛز زَن سُہ یِکوَٹہٕ رَلٲوِتھ چھُ یہِ چھُ برونٛٹھ کُن اوٚتن واتناوُن اَتھ چھِ زِنہِ بَرگہن لاگٕنۍ پَتہٕ چھُ اَتھ برونٛٹھ کَنۍ دٔچھِنۍ کِنۍ پانَس دٔچھِنۍ کِنۍ یِمَن سیرٮ۪ن برونٛٹھ کَنۍ تھاوُن کَوٕلۍ اَکھ یۄس زَن ہُتٮ۪ن کَلشَس نِش ٲسوٕ تھٲومٕژ سۄے کَوٕلۍ چھِ اوٚتن کَلشِچ کَوٕلۍ سۄ چھِ اوٚتن واتناوٕنۍ تہٕ اَمہِ سۭتۍ پَتہٕ چھُ یہِ اوٚگُن زالُن اوٚگُن زول اَمہِ پَتہٕ چھُ اوٚگُن زٲلِتھ اَتھ کَولہِ منٛز یۄس اَتھ سیرٮ۪ن برونٛٹھ کَنۍ تھٲووٕ تۄہہِ یۄس کَلشَس نِش ٲس یۄس اوٚتن واتنٲوٕ اَتھ منٛز چھِ ٹیٖکہٕ رَژھِ ہنا ترٛاوٕنۍ بیٚیہِ چھِ پوشہِ برگہن ترٛاوٕنۍ تہٕ اوٚگُن زٲلِتھ چھُ پَتہٕ ترٛاوُن اَتھ کَولہِ منٛز تیل پھٔلۍ ہنا أتھۍ کَولہِ منٛز زٲلِو اوٚگُن تُلِو تیل پھٔلۍ ہن ترٛٲیِو اَتھ کَولہِ منٛز ओम पात्रम तिलाक्षतमिश्रम कुसुमोदकविश्र अग्निचक्षानिदवागी प्रणीतमभिधीयते प्रणीतमाननतिथाप्यं स विष्णुनाति संशयः। वै मारा गो अत कवलि मज टिक रचना हना त्रावनि पोश बर्ग हना त्रावनि अमि सति दिन लवि हना अत ओगनस कुन संवासृजामिति दाभ्यां पुष्पाणां संवर्षितं हृदयं संसृष्टं मनो अस्तु वा संसृष्टा तन्वा सन्तु वा संसृष्टा प्राणो अस्तु वा सम्प्रिया प्रिया तन्वा सम्प्रिया हृदयान् आत्मा वा सुसम्प्रिया सम्प्रियः तनुममुः। वै मारा गई दरबि तुजहन जालनि यम गई दक्षिण किन ओगनस त्रावनि निरदग्धं रक्षो निरदाराति रूपाद अग्नि अग्निमामादंशि निष्क्राव्यादं सीदाति यजनां वह करू मारा प्राणायाम प्राणायाम कुरियात देव प्राणायाम करित अमे कावले मज नाव लावा अत ओगनस कुन रितम दासतीना परसमोहामे संतर्तीना परसमोहामे रतम दास रित्सताभ्यहं ता परसमोहामे रितं दासतीना पर्योख्यामे सत्यं तर्तीना पर्योख्याम रित्सताभ्यहं ता पर्योख्यामे रतं दासतीना परिषञ्जां सत्यं तर्तीना परिषञ्जामे रसदाभ्यहं ता परिषञ्जां यज्ञस्य शान्ततेहरसे त्रण्यां वङ्गि दर्भतुजहन् चौन अंदन त्रावन अत ओगनस यज्ञस्य शान्ततेहरसे यज्ञस्य शान्ततेत्रण्यामे पूर कुन पूरस्ता दक्षिण कुन दखनता वतरता वतर कुन पश्चात इतिस तरे पश्चिम कुन अख जहन पत गई टेक रचना तुलिन त्रावन ओगनस अग्नये शुकारूढ़ाय सहसदा त्रिनेत्राय तेजरूपाय समालपणं गंधो नमः त्रयोस पोषाना पोष बरगना अगनस अर्घ नमः पुष्पम नमः वह गई दरबे तुज कड़न जलित यम गई जालनि पत युस वुष्क तोमुल ब्रोंठ कन यव तेल तुम ब्रोंठ कन छु बड़ सुगंधित अत गो मंजस त्रावन यम दरबे तुज जलित इदम हवे प्रजननं मे अस्तु दशवीरं सर्वगणं सत्य आत्मासने प्रशासने पशुसने अभयसने लोकसने अग्निप्रदां बहलामे कुरुतो अन्नं पोयुरेतो अस्मासु दत् घृतेन समृपेशतम अवेगहार्य त्रविस ग्याव रचना अत वुष्कन सतिन ग्याव रचना कारन सह त्रै तुमन वुष्कन सतिन कमै रचना रट्यु मारा वन पोषणा अथस मन महाराज ओम मुक्ता विद्रम हेमनेल धवला छायार्मुखात्रीक्षणा योक्तां यद्दरिबद्धरत्नमुकुटां तत्त्वात्मवर्णात्मिकां गायत्रीं हृदाम्बयां कुशकरां शूलं कपालं गुणं शङ्खं चक्रमथारबिन्दुयुगलं हतरवनहन्तिं भजे त्रयं हर पोषण अग्नस। आयात वरदा देवी त्र्यक्षरा ब्रह्मवादिनी गायत्री छंदसा मातर ब्रह्मयोनि नमोस्तुते। त्रेयि लटि बे पोषाण आयात वरदा देवी त्र्यक्षरा ब्रह्मवादिनी गायत्री छंदसा मातर ब्रह्मयोनि नमो। ओम आयात वरदा देवी त्र्यक्षरा ब्रह्मवादिनी गायत्री छंदसा मातर ब्रह्मयोनि नमो। त्रय महाराज पुष्कतमल फलान फलान। ओम अग्नये स्वाहा ओम भू स्वाहा ओम भुवा स्वाहा ओम सा स्वा ओम भूर्भुवः सा स्वाहा ओम भो स्वा भवा स्वाहा ओम सा सा ओम महा स्वाहा ओम जना स्वाहा ओम तपा स्वा ओम सत्यम सात्रावन मुष्क फलान फलान महाराज थे। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। त्रावण महाराज बे पोष बर्गना अग्नस्कन अस्मित वर्णामाशां दृशे नाम वप दृशे नाम अन्न दृशे नाम क्षत्रे नाम वप क्षत्रे अन्नु क्षत्रे नाम षण्वते नाम वप षण्वते नाम सत्य नमो असत्य नमो जाताय नमो जनिष्यमानाय नमो भूताय नमो भविष्यते नमः चक्षे नमः शत्राय मनसे नमो वाचे नमः ब्रह्मणे नमः शता नमः तपसे नमः भूतं भव्यं वषर्दा रक्षं यजुर्वषर्सा नमः गात्रे दृष्टं सहिते वषर्दा पृथ्वी अन्तरखं दुर्वषर्सा नमो अन्नं कृष्णर्वषर्दा पिता पुत्र पुत्र वषर्सा नमः प्राणो व्यानो अपानो वषर्सा भूर्भुवः सर्षर्सा नमः यो विश्वतक्षरोता विश्वतो मुख विश्वतो वत विश्वतस्मात् फलान फलान मर अग्नस्म मन की गस्परणं पूर्ववस मनस्मत् ओम संभाव संपित्र वा पृथ्वी जनयन्देव आ ब्रह्मण ब्रह्मण ब्रह्म वर्चक्षजायतामस्मराक्षराडनैश्वरेश्वर महारथो जय तुग्जरतेनोरुडा अन्नोडानाश्वसप्तरतेष्णोरतेजा पुरेन्द्रयश सभ्य युवा यजमानस्य विरोजहतां निकामिनि कामिना पर्जन्य वर्ष फलवोचरणामुषदया पठन्तां योगक्षेमो नकल पोषणामरऋतु अस्म चतुर्भुजाः महाकसः त्रगोहाजमहां त्रिलोचनाः महारकिरे दशव्यत चतुर्मुखाः कगता मयः जलः वेदे सूर्यः पाञ्चमुखे नमाम्यहं त्रयमर अग्नस्य पोषां त्रयमर बेवुष्क फलान फलान मोजो स सवोच बल्लामसे ब्रड देवानं माणकिन कसंबोर्भव समांतर पर्णो मोजो स सवोच बल्लामसे ब्रड देवानं दामानामसे विश्वामसे विश्वायो सर्वामसे सर्वा अभिभूहं देवाच वा असुराण संवेद असमतानाकाय अन्तर्दिशे दूतवैर्य मन्यादं परिग्रह संवत्सरवन अन्तर्दिशे चतुर्विंशते गायत्राक्षर चतुर्विंशते संवत्सरे मासद्रव्यत्रयतरणवयवपवसर तयितं भविष्यति तविहत असुराः वैर्विश्वकर्मण देवास्मिन् तराचनो पर्वतते देवार्यदुर्पाशानोषस्य सवोच बल्लमस्य व्रज देवानां दामानामस्य विश्वामस्य विश्वायो सर्वामस्य सर्वा अभ्यबोरते स देवानो पर्वततः ततो देवा अभवन परासुर अभवन अग्रयमष्टकप निर्वपदे भ्रातृवर्माना सब्रतमानवा तमसदिते रज विमृशितो तव वीर्य संवत्सरावो जय वीर्यं भ्रातृमेव सन्वीर्या परा भवति सैषा गायत्री नाम चतुर्थो क्षेत्र संवर्गे श्री महागायत्रे स्वाहा सावित्रे स सरस्वती सा स पारचन ऋतु अर्कफलन अस्मत्रयो अस्मत् पारचन रचन अंजन निर्मारस्मत् अंजन मंत्रो हमेना तर्विना आत्मन वामना कायोपहर्जता पाप निवारणार्थम वर्णन मारा शिवरात्रि व्रत निमित्तं महागायत्री देवी संतन महागायत्री सावित्री सरस देवपान ढकसलाई वहना साहेब सरस्वती प्रयतां प्रयता संतो त्रावण मारा बेवुष्क फलन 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 मानकिनो मोर्ब अधर्यम यज्ञ असो देवा औषधि पशु वेदनाय विषस्म भूता द्रव अस्तो देवा सर्वमा सग्रता वा देव यज्ञम यह वधिमा पाजो पर्वता एव विचाचल यंत्र एव ध्रुवातिष्णः यज्ञं वदर त्रावण पुष्प फलान फलान इमाम यंत्र आद्य धर ध्रुवं ध्रुवं द्रवेण हविषः तस्मा सोमा आद्य ब्रुव तस्मा व ब्रह्मानस्पति ध्रुवाद्य ध्रुवा पृथिवी ध्रुवा सा पर्वत ध्रुवं विषमेदं जगत् ध्रुव राजा विषामस्य महिता पृथिवी जना इमां यज्ञ मिमिक्षतां विव्रतानां परेम विपरी तथा पर्वतानां क्षत्रं विव्रत पृथिवी प्रया भूम्या प्रवर्तते महाराजेन श्रीमय निश्चित गणपति गणेशदा होता विव्रतं कवीनानन्दते तथा क्रिया किंचन रे महामार्गमग्वन् चित्रमर्थ कुमार मत युवते सम्बोधं गुहा व्यवर न ददाति पितृ अनेकमसनमि निजाना सा पुरा पाशिन्ते होता मर अस्य परवारदामाद्यमच्चिनाथ प्रमोदेन श्रियन्ति विवप श्रीमां देवेटोषतामियं षण्मे बिर्वे सङ्गाय वारुडा सानुगिरिन तविषविरुर्म परावत। पद्मोच्छेदः पद्मावरणः तामेवपहवेश विश्वकर्मा विश्वदेवा विश्वदेदादर्शता श्रीडा सम्मासुज ब्रह्मदेवानां पदवी कवीनां ऋषिव स्त्रावण पुष्प फलान फलान कवीनां ऋषिव प्रारामयेषां रगां शेणोगत्राणां समः पव्यतारे वाहन पादन विष्णुतवति वीर्याणां रघुवानां भीमा कोचोरगिरि यशारुषदृशव्यक्रमणेश दीक्षयाति भुवनानि विश्वा यो रुद्राग्नौ यो अप्सयो ओषधीषु यो वनस्पतिषु यो रुद्रविष् भुवन विविश तस्मै रुद्राय नमो आसुदेव अग्निमीडे पुरोहितं यज्ञस्य देवमृतजमुतारा रत्नदत्त ईशितर्जिता वय वासपाय वासुदेव वासवेदो प्रप्रे श्रीशतमाय कर्मणे अग्नाय हिवेदय गृह्णानो हवेदातये निहोता तदीपरे शन्नो दिवेरवेष्टये अहं भवन्तो वेदयेषं योरवेषव अहं पितॄणां सविदा तमहव्यसनपातं च विक्रमणं च बर्हि सदया सदया सतस्य भजन्ता पितस्य यः कामे वोषिते विष्णुवासा अग्रणो मे धर्मे शिवे विषय वर्धन्तु दासजते गिरो मे यं पादो सचिवे सदान पादो सचिभिः सदहन पादो सचिविदं फाल्गुनी शक्त्या फाल्गुनी शक्त्या पादो सचिवे सदहन पादो सचिवे स्वचिभिः सदहनः सचिभिः सदा फाल्गुनी शक्त्या जग्निक्रिया स गोविन्दा दुर्गा त्र्यम्बका वर्ण जग्नपुरुषाग्नि शतात् अग्निकाय सत्रमकाय सवर्ण स यज्ञपुरुष अग्निशातादिव्यासर्गणीय पूर्वे ओं ह्रीं श्रीं देवी पुत्रवड्कनाथाय स्वाहा। ओं प्रधान ब्रह्मरात्रि भ्रातृ प्रपदे जनने सर्वभूतिमिने विशीन्यं भद्रां भगवते कृष्ण विश्वसे जगतो निशां त्रावण पत्रां हरपुष्पफलान् फलान् संवीक्ष्यं समीन्यं ग्रह नक्षत्रं प्रपन्नोऽहं शिवं रात्रि भद्रे परामशि मही स्वाहा। कालरात्रे स्वाहा ताररात्रे स्वाहा राग्निरात्रे स्वाहा शिवरात्रे यो रुद्रो अग्नौ यो अप्सौषधिषु यो वनस्पतिषु यो रुद्रविष्णुभुवन विविश तस्मै रुद्राय नमो वासुदेवा स्वाहा। हम क्षत्रस्य पतिन वयं हितनजयामस्य कामशं पोषदासनमृडाति पूर्वे ओं ह्रीं श्रीन्द्रियपत्रवड्कनाथाय स्वाहा अग्नये बोधबलिव्याय स्वाहा दक्षिणे अग्निवेतालराजाय स्वाहा नन्दते बहुखातकेश्वराय स्वाहा पश्चिमे स्थान क्षेत्रपालाय स्वाहा वायव्ये मङ्गलराजाय स्वाहा वज्रयोग्निबलिव्याय ईशान्ये विषक्सेनाय स्वाहा वरदे वदजयसेनाय स्वाहा पातले तेजाय मदी चण्डाय स्वाहा शिवरात्रि यागदेवताभ्यः स्वाहा पोषणमरभे ओं देयाय सदा सवितृमण्डलम देवाः नारायणः सरसजा सदस निवेश केयहरवाहन कनककुण्डलवान् किरीटे हरे हिरण्यमय वपुर्दृश कुचकहरः व्याक्पोषान्त्रै व्याक्पोषान् अथ स्मदंशाता कारम भुजगशयनम पद्मनाभम सुरे शम विश्वा दारम गगन सदृशम मेघवर्णम शुभांग लक्ष्मी कातम कमलनयनम योग बिरदा नगम्यम वंदे विष्णुम भवभयहरम सर्वलोक कनाथम त्रवण बेपोष बर्ग बर्गन अनुषभ शोकदस्य त्रिशुबन्तस्य देवता विश्वात्मा पुरुषा साक्षात् ऋषि नारायण समृदा पुरुषमिदा व्याक पोषण मर अग्नस पुरुषमिदा पुरुषे नारायण त्रय मरामा मुष्क तोमल फलन फलन अगर्त अगर्त मुष्कात्मा क्रियम चासन बेतमल मशान त्रय सुति त्रय आहुति अग्नस। ओम सहस्रशीर्षा पुरुष सहस्रक सहस्रवास भूमि विशतव्रततिष्ठतिसङ्गोलं पुरुषय वेदं सर्वं यद्भूत यच्च भगवतं रत स येषाणां यद्धानिनातिरोहति एतावान् महिमा तुजयामस पुरुषपादोषे विश्वभूतं त्रिपादसम्राटं दिव्ये त्रिपादृदं पुरुषपादोषे अपवद्व ततो भूम्य विश्वव्यक्रमशनराण्डशनि तस्मादिराडजायत विराजोऽति पुरुषजतो अतिरक्षित पठत भूमि माता। यत्पौरशना हवेशा देवः जगदामातनव वस्वाशासीदातं कृष्मायदमा शारदा हवे तं जगदां परेशा प्रोघ्नं पौरशं जातमग्र तेन देवाय दन्ता साधारचरचय तस्मादग्ना सर्वावता सम्प्रतं प्रसदा पुष्मता जगदेवाय हव्यानाहरण्यानाग्रामाचय तस्मादग्ना सर्वावता ऋचा सामानि जग्नेरि छन्दांसि जग्नेरि तस्माद् ज्योतिष्मादाजायत तस्मादश्वा अज्जायन्त एक चौपायात गवो जग्नेरि तस्मात् समाजात अज्जावय यत्पौरुषं वदतो कथ्यताव्य कल्पयन मुखमुखं शकाव कबाहो कावहर पादावचते ब्रह्मणो शतमुखमो शतबोहोराडिन्यकृत् ऊरु तदैश यद्वैशा पद्माशुद्राज चन्द्रमा मन्नसो जाता चक्षुश्रिया अजायत मुखाचन्द्र च प्रणवायुः राजायत हनाभ्यासीदन्तर श्रीशरणाद्या संवरदातः पद्मां पुंविरदेशा तद्दालोकमाकल्पय सप्तशासन्नपरिहितयात्रे सप्तसंहिताकृत् देवो यदगणातनवाह्ना बन्धन पौरुषं यज्ञेन यज्ञमय्यः देवः दाने धर्माणि प्रथमन त्योः नागमहिमानः स्वचिन्ता यत्र प्रवेशाद्यासन्ते देव बेपोषण मातार्णमामि कमले कमलायताक्षि श्रीविष्णुरः कमलवासिनि विष वमाहताक्षिरदजे कमलको मलकरे बगाहरे लक्ष्मीः प्रसीद सतता नमता शरण्यहं त्रावण बे त्रयो अग्नस्य पोषण मरा त्रयो पुष्प फलान् फलान् बे मरा ओम रथे केशव ऋषभ से वादे वादे पर्जन्य वरुण से षण्मेन्द्रम या देवी सभा जे जानासि यमगा संवर्धता संवेदनाय हजने दपेनि या हिरेणि घोषेश पुरुषेश इन्द्रम या देवी सभा जे जानासि यमगा संवर्धता संवे सिंहे वाग्रवताय प्रदा कोतिरीशराग्र ब्रह्माण्य सूर्य इन्द्रम या देवी सभा जे जानासि यमगा संवर्ध या रडन्ह दुन्दावाया तमश्य ग्रंथि पुरुषसे मायो इन्द्रम या देवी सभा जे जानासि यमगा संवर्धता प्रियम कोरो देवेशु प्रियम राजा सोमा कोरो प्रियम विशेषु गोपद मयि देहि रुचार्जमतास् विष्णु परमं तद्वप्रासोपनो जाग्रवहंसा समिते विष्णु परमहं पदं स्वाहा भगवती वासुदेवाय स्वाहा संकृष्णाय प्रद्युम्नाय स्वाहा निरुद्राय स्वाहा सत्याय स्वाहा पुरुषाय स्वाहा अच्युताय स्वाहा माधवाय गोविन्दाय स्वाहा कुबरसहस्रनाम्नि विष्णुलक्ष्मी सहित नारायण ओम यो रुद्र अहनयो अप्सुषिदिषु यो वनस्पतिषु यो रुद्रविषुभवना विविश तस्मै रुद्राय नमो देवाय स्वाहा भगवती भवाय देवाय स्वाहा सर्वाय देवाय स्वाहा रुद्राय देवाय स्वाहा पृथ्वी देवाय स्वाहा उग्राय देवाय स्वाहा महादेवाय भीमहादेवाय स्वाहा ईशानाय देवाय स्वाहा पारसाय परमेश्वराय गणनन्ता गणपतिं हवामहे कं कविना ब्राह्मणं ब्राह्मणस्पति आनाशुदेशि साधनं स्वाहा ओं भगवती विनायकाय स्वाहा एकदन्ताय स्वाहा कर्णपिङ्गलाय गजाननाय स्वाहा गजमुखाय स्वाहा लम्बोदराय स्वाहा बालचन्द्राय स्वाहा हेरम्बाय आखूर्थाय स्वाहा विघ्नेशाय स्वाहा विघ्नभक्षाय स्वाहा बलवासाय श्रीमहागणेशाय स्वाहा चतुर्देवानां मधुगानिकां चक्षुर्मित्रस्य वर्णस्य अप्रातः पृथ्वी अन्तरिक्षं सूर्यात्मा जगदात च ओम राम ह्रीं सत्सूर्याय स्वाहा सप्तर्षाय स्वाहा अनशाय स्वाहा एकशाय स्वाहा प्रत्यक्ष दिवा परमार्सारति उज्ज्वल प्रभास आदित्य स जात वेदस्य सुनवाम सोमारति यतो नेता हति वेदा सोना परशा अतिविषम दुर्गण भगवती अहमाय सा कामाय चार्वंगे सा टंगधारिणे सा ताराय सा पार्वती सा यक्षिणे श्री शारका भगवते सा श्री शारदा भगवते सा श्री महाराग्नि भगवते स्वाहा श्री जाला भगवते सा ब्रीडा भगवते सा वैखरी भगवते सा वेदसा भगवते स्वाहा गंगा भगवते स्वाहा यमुना भगवते स्वाहा कालिका भगवते स्वाहा शतलक्ष्मी महालक्ष्मी स्वाहा महात्रिपुर सुंदरी भगवत सहस्रनाम्नि देवी भवानी सा सहस्रनाम्नि दिनै यष्टिदेवी नाभान्तिक सेतुन परं तं सन्नाभान् परितिक त्रावण आहुत्यं स्वाहा ओम यत यंत्र भयामहे ततो न अभयंकर मागवन छगदि तौ निमतिष्णाभयंकरे देवी भवन शंसगायत्रि हराशिदं को भैरव ओम को भैरवाय स्वाहा ओम भव समहरद दहलट परम अखक मंत्रान परन अखक आहुत्यं त्रावण शुद्ध दहलट अख मंत्र पूर परुन त्रावन अख आहुति दोयम मंत्र परुन त्रावन दोयम आहुति इथे पे 10 लटि 10 मंत्र परुन त्रावन 10 आहुति हम पत्रावन मला बेवुष्क फलन फलन इथे पर जावते शान यमा रक्ष तारो चतो रक्ष पद रक्ष न ताभ्यामिने परिदेह राजाना सति चास्मानमियं च यत्र वेतद् वनस्पति देवानां गुहानाम तत्र हव्यानि कामया गहं मुञ्चामेत हविष जीवना काम अज्ञातवतराग्निसंग्राह्य जग्राह्य एते वैते देनं तस्य इन्द्राणि प्रमुखमेनं अङ्गादङ्गा लोमन लोमन जातं पर्वाणि पर यक्ष्म सर्वात्मनुते उम्बोर्भवस् तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि न प्रचोदयात् उम्बोर्भवस् तत्सवितुर्वरेण्यं भर्गो देव देवमहे धियो यो न ब्रह्मतात् विष्णु। प्रदत्त विष्णु परमहम पद لاگن تُلان وُشکم مچھنا لاگن پانہٕ ڈٮ۪کس کُن پتہٕ دٔچھنِس پھیٚکِس پتہٕ کھوورِس پھیٚکِس پتہٕ سیٖنس کُن ترٛاوٕنۍ أگنس اندراگنم برم بورم یتھوگنم وشے دیوا ناتے وِدنتے شو تنتریدا سردا مہاتم جرام گشم جیوا سوہا رٹن توٚملہٕ پھلنا اتھ منٛز مرا کھوورِس سۭتۍ کاولہِ ہن اتھ منٛز پان رچھان یِہوے دۄدٕ پہن ترٛاوٕنۍ اتھس پٮ۪ٹھ مرا پانا دٔچھنِس اتھس پٮ۪ٹھ انینا منتر ہومینا ترپینا آتمنو وہمنا کایو پہارجتا پہپ نِوارناتھم श्री शिवरात्रि व्रत निमित्तं महागणपति कुमार श्री सरस्वती लक्ष्मी विश्वकर्मना द्वारिता प्रजापति ब्रह्म कलदेवता ब्रह्म चातुर्विदेश्वर सानुचर फाल्गुनि शैत चग्नि क्रियास्थ गोविंद दुर्ग त्र्यंबक वर्ण यज्ञ परश अग्नि शांतादया पितृगण देवता पितृगण देवता कालरात्रि ताररात्रि रागिनी शिवरात्रि शिवरात्रि पूर्वे देवी पुत्र बड़कंद्र अग्नि बोधबल दक्षिणी अग्नि वेताल राज नंदी भोगाकेश्वर पश्चिमी स्थान क्षेत्रपाल वायवे मंगल राजा उत्तरी योगिनी बल ईशान्य विषक सेनावर्ती जय पातरे तेजा मध्ये चंडा समस्त शिवरात्रि यागजताव्य वासुदेवा भगवती वासुदेव भगवती वासुदेव संसंगवंत गोपर सहस्रनाम विष्णु लक्ष्मी सहित नारायण भवदेव सर्वदेव उग्रदेव भीमदेव उमादेव सदाशिव पार्वती सदा परमेश्वर विनायक एकदंता कृष्ण पिंगला गजानन गणमुख लंबोदर भालचंद्र हेरंबा अकोर्थ व्यग्नक्ष बलवास श्री महा राम रीम सा सूर्या सदर्श अनश एकश अंजलश पतिदेव परमात्मा प्रभासना भगवती आमा कामा चार्विंगी टंगधारिणी तारा पार्वती यक्षिणी श्री शारका भगवती श्री शारदा भगवती श्री महाराग्नि भगवत्या श्री जाला भगवत्या ब्रीडा भगवत्या वैखरी भगवत्या व्यतसा भगवत्या गंगा भगवत्या यमुना कालिका सत्र महासहस्र नामनि देवी भवानी सहस्र नामनि हरष्णम का भैरवा महागायत्री सहस्र सहज हरकादेव वडकादेव पंचमरतं होमेन प्रियतां प्रियता सन्तु वरदः मे भवतु ततो वशदेव सदस्य वह मरा गई ژۄچہِ انناونہِ برونٛٹھ کُن یہِ ژۄچہِ تھالہٕ یۄس چھِ یہِ گوٚو برونٛٹھ کُن اَنُن تہٕ دربہِ تُجہِ زٕ گژھن کڑنہِ یِم أگنہٕ منٛز زٲلِتھ یِم چھِ ترٛاونہِ یِمن ژۄچن پٮ۪ٹھ وشدیو سدस्य सर्वतो अग्रस्य अन्नस्य जुहुति पाकस्य घृतेन समर्पि यजमान यजमान स्वस्थ शतम अभेगार्य گٮ۪ورٕ چھنہ لارنٕے یِمن ژۄچن یِتھَے کَمٕے پیٖنٛتہِ ہنا تُلِو مہراج وۄنۍ یہِ ژۄچہِ ؤرِ ہن اکھ تُلِو کھوورِس اَتھس منٛز بیٚیہِ سۄ دربہِ تُجہِ ہن یُس زَن زٲلِتھ ترٛووہس یہِ تہِ چھُ کھوورِس اَتھس منٛزٕے رَٹٕنۍ وۄنۍ چھِ اَتہِ اَمہِ منٛز ژۄچہِ رَچھان ژَٹٕنۍ سۄ چھِ أگنَس منٛز ترٛاوٕنۍ اَمہِ ژۄچہِ ؤرِ منٛز اوم اگنیے स्वाहा ओम महादेव अग्नये स्वाहा यत् वत्रदा सोमाय स्वाहा इति दक्षिणता तुर्मिति मित्र ژَٹٕنۍ ژۄچہِ رَچھان ترٛاوٕنۍ أگنَس मित्राय स्वाहा वर्णाय اگر یہِ ژۄچہِ وور مۄکلہِ بیٛاکھ ژۄچہِ وور چھُ تُلُن تَتھ منٛز ترٛاوٕنۍ رَچھان वर्णाय स्वाहा इन्द्राय स्वाहा इन्द्राग्निभ्यां स्वाहा विष्णुभूतिभ्यां स्वाहा प्रजापतये स्वाहा अनुमत्ये स्वाहा धनन्तर्ये स्वाहा वासुपतये स्वाहा वासुदेवाय स्वाहा संकृष्णाय प्रद्युम्नाय स्वाहा अनिरुद्राय स्वाहा सत्याय स्वाहा पुरुषाय अच्युताय स्वाहा माधवाय स्वाहा गोविन्दाय सहस्रनाम्नि विष्णुलक्ष्मी सहित नारायणाय स्वाहा त्रय तुम्हारा सॉरी ژۄچہِ رَچھان أگنَس یِم دربہِ تُجہِ ہن یِم زَن اَتھس منٛز آسوٕ یِم تہِ ترٛاونہِ أگنَسٕے نارایण ہय स्वाहा أننٲیِو پرٛٲپیُن اَتٮ۪ن پانَس برونٛٹھ کُن یُس زَن پرٛٲپیُن چھُ آسان یُس زَن پَتہٕ تُہۍ کھیٚیِو یِمو ژۄچو منٛز ترٛاونہِ تَتھ منٛز تہِ ژۄچہِ ؤرِ ہن زٕ ترٛےٚ أتھۍ پرٛٲپنہِ سۭتۍ کٔرِو پرٛٲپنہِ سٲری تھپہِ ہن تتہ نویدم امرتم شمدرِہا امرتم گرتے اَمہِ منٛز یُس یہِ ژۄچہِ آسوٕ یِمو ژۄچو منٛز چھِ ترٛٲیِو ژۄچہِ ؤرِ ہن اکھ زٕ منٛزس अमृतम शमद्रे अमृतम ग्रते अमृतमासु چھُ پرٛٲپیُن अमृतमासु अमृताय तं नैवेद्यं सावित्राणे सावित्री सदा सतपस्मा पोषणास्ताभ्याम् आदिति महागणपति कुमाराय श्रेय सरस्वती लक्ष्मी विश्वकर्मण्य दोहर्जता प्रजापति ब्रह्मणि कर्षयता ब्रह्मण चातुर्विदेश्वर सानुचर रथपति हर फाल्गुनि शक्ति चग्नक्रिया स गोविंदा दुर्गा त्र्यंबका वर्ण यज्ञपुरुष अग्नि शांतादिव्य पितृगण हजबा कालरात्रि ताररात्रि राग्नि रात्रि शिवरात्रि पूर्वे देवी पुत्र वडकनाथ अग्नि बोध बलि दक्षिणी अग्नि वेताल राजाय नंदति बहु खाकेश्वर पश्चिमी स्थान क्षेत्रपाल वायव्य मंगलरा उत्तरी योगिनी बलि ईशान्य विश्वसेना वरदी जयसेना सौर्य करिव प्रयत्न स्थाप्यहन वरदयी जयसेना पातले तेज मदी चंडा सम शिवरात्रि जोता भगवती वासुदेवा संकृष्ण प्रदम्ना अनुराधा सत्या पुरुषाटता माधवा गोविंदा सहस्रनाम वैष्णवी लक्ष्मी सहित नारायण भगवती भवादिवा शर्वादिवा रुद्रादिवा पृथ्वीदिवा उग्रादिवा भीमा महादेवा ईशानादिवा ईश्वरादिवा परमा सदाशिवा पारसा परमेश्वर विनायका एकदंता कृष्ण प्यांगला गजानन गणमुख लंबोदर भालचंद्र हेरंबा खोर्ता विघ्न शाही विघ्न बक्षा बलबास श्री महागणेश अग्निम कुमार षण्मुख मयूरवान सेनाधिपति कुमार ह्राम ह्रीं ससूर्य सप्तर्षान शयक संजल प्रत्यक्ष देवा परमार्थ तेजुर्वा प्रभासा अजिता भगवती आमाय कामाय चार्विंग टंगदा ताराय पार्वती यखन श्री शारका भगवती श्री शारदा। ज्वाला भगवते श्री महाराग्नि भगवते श्री ज्वाला भगवते ब्रीडा भगवते वैखरी भगवते वेदसा भगवते गंगा भगवते यमुना कालिका भगवते शतलक्ष्मी महालक्ष्मी महात्रिपुर सुंदरी भगवते सहस्र नामनि देव अभयंकरी देवी क्षमंकरी भवानी सर्वत्र गायत्री यहराश देपते श्री यहराश भैरवेंद्र वज्राचा अग्निशक्ताचा यमादंडाचा खडगाचा वर्णापाठ वायवी ध्वजाचा कुबेरा गदाचा कृष्णा ब्राह्मणी पद्माचा विष्णू चक्राचा नंदादिभ्या अष्टोभ्या कुरुनागदेवताभ्या अग्नादिभ्या वनचरमोजभ्या कुमार भौमाभ्या विष्णुपदाभ्या बृहस्पति सरस्वती शुक्राभ्यां प्रजापति शनाचराभ्यां गणपतिरोहभ्यां ब्रह्मद्रवाभ्याम् अनंतागासाभ्यां ब्राह्मणी कुर्माद्रवा अनंत हरिलक्ष्मी कमला शिखादिभ्या पंचतारिंशद्वासुर्भयाजदाभ्य ब्रह्मादिभ्य मातृभ्य गरादिभ्य मातृभ्य राकाजदाभ्य त्रिकाजदाभ्य शनुजदाभ्य यामेजदाभ्य रुद्रेजदा वरुणे देवताभ्य बृहस्पति देवताभ्य अम्बोर्देवताभ्य अम्बुवाजदाभ्य ओम सरजदाम्बुर्वसदा अखंड ब्रह्मांडद्रव्य अवद्रव्य महागायत्री सावित्री सरस्वती हरिकादिभ्य वडकादिभ्य वतन अमृतं दिवं प्राकाश ददे मंथन अनम अमृतरोपिर नैवेद्यं प्रथमता स ब्रह्म अदेतावजदवैधि फाल्गुन मासे कृष्णापकस्य महापरिणाम गुजतो अमुकवारा सरान्यत आत्मनो वामनः कायो पार्जता पापनिवा शिवरात्रि व्रत निमित्तम ओम नमो नैवेद्यम नैवेद्यामे नमः। भाई मारा गो थो तुम प्रापन थोद तुलित वन कम कर वन दरब त्रावन अत अगनस दक्षिण साइड पूर कुन बुथ कर अड़हन त्रावन दक्षिण कुन बुथ कर यह एल शेप मज त्रो गो जेशर सान अगनस दक्षिण किन त्रावन जेशर सान दरबस 2 तजि मगर अथ त्रावन पे बनिमस यह एल शेप मज दक्षिण कुन बे 2 तजि वन तुल अख ژۄچہِ ؤرۍ اَتھس منٛز یۄس یہِ پوٗر کُن بُتھ کٔرِتھ درب چھِ اَتھ چھِ ترٛٮ۪ن جایَن 1 2 تہٕ 3 ترٛیٚیہِ لَٹہِ اکھ ژۄچہِ پیٖنٛتہِ ہن تھاوٕنۍ گۄڈنٮ۪تھ کھوورِ سایڈٕ نیُن دٔچھُن کُن پَتہٕ چھِ دٔچھِنۍ کِنۍ اَنُن ترٛاوُن کھووُر کُن یِہوے پٲٹھۍ ہوٚل ہوٚل چھُ یہِ پَکناوُن ترٛاوُن چھِ اکھ ژۄچہِ رَژھِ ہن اوم تکہِ بو تکھاے ناما وب تکھا اکھ ژۄچہِ ؤرۍ ہن تھاوٕنۍ گۄڈنٮ۪تھ یہِ چھُ کھوورِ سایڈٕ شروٗع کَرُن تکھاے ناما وب تکھاے ناما امبا ناما سنمتہِ آیہِ 3 پَتہٕ چھُ اورٕ پھِرُن واپس بیٚیہِ کھووُر کُن یورٕ نیُن دٔچھُن کُن پَتہٕ اَنُن کھووُر کُن پَتہٕ بیٚیہِ دٔچھُن کُن پَتہٕ بیٚیہِ کھووُر کُن یِتھَے پٲٹھۍ چھِ یِم ہیوٚر تام تھاوٕنۍ 36 حِصہٕ بہٕ پَرٕ منتر اکھ اوم تک بو تکھاے ناما وب تکھاے ناما امبا ناما سنمتے دھولا ناما سنمتے نتے ناما سنمتے چبنی کا ناما سنمتے 36 چھِ یِم ہیوٚر تام تھاوٕنۍ 3 تھاوٕنۍ لٲنہِ ابرنتے ناما سنمتے میگنتے ناما سنمتے ورشنتے ناما سنمتے نندنے نمسے سُبگے نمः सुमंगले नमसे भद्रंकरे नमसे श्रेहरंकेशाय नमः वनस्पतिभ्यो नमः धर्माय नमः अधर्माय नमः मृत्युवे नमः मृद्भ्यो नमः वरुणाय नमः विष्णुवे नमः वैष्णवराग्ने नमः बोधिभ्यो नमः इंद्राय नमः इंद्रपर्षिभ्यो नमः यमाय यमपर्षिभ्यो नमः सोमाय नमः सोमपर्षिभ्यो नमः वर्णाय नमः वर्णपर्षिभ्यो नमः ब्रह्मणे नमः ब्रह्मपर्षिभ्यो ऊर्ध्वम् आकाशाय नमः थंडे नमः देवांचर बोधिभ्यो नमः नक्तंचर बोधिभ्यो नमः शतक्षादिवा बल्या 36भ्यो अन्नम नमः अन्नम नमः अन्नम नमः रटिव अथस मन पाँच छन त्रेयमन ژۄچن پٮ۪ٹھ کَنۍ آچ مُنی ہم نمः کٔرۍ تمارا وۄنۍ کھووُر کُن یِوان ہن یُس زَن یہِ دٔچھُن کُن بُتھ کٔرِتھ اَتٮ۪ن یہِ درب چھو ترٛٲومٕژ تہٕ اَتھ پٮ۪ٹھ رٔٹِو اَتھٕ تیل پھلنا ترٛٲیِو اَتھس منٛز بیٚیہِ رٔٹِو پامہٕ چھنا समस्त माता पितृभ्यो द्वादश दैव खोवरी योनि समस्त माता पितृभ्यो द्वादश दैवतेभ्यः पितृभ्यः पोपृष्टि दर्भासन दीव दर्भि लव्यहन पानि सۭتۍ تِلو دَکٮ۪ن آونے انم सदा لٲگِو نیٚٹھ زٕ اَتھ دربہِ پٮ۪ٹھ یہِ چھُ دٔچھُن کُن بُتھ کٔرِتھ چھِ أتھۍ پٮ۪ٹھ یَتھ لَوِ ہن دِژوٕ لٲگِو نیٚٹھ زٕ پَتہٕ لٲگِو یِم أچھَن کُن उषंत सा हवा महा उषंता समिति में उषण शत आवह पितरन हविषी अतवी वۄنۍ گژھِ کھووُر کُٹھ تھاوُن نٮ۪مرٲوِتھ دٔچھُن کُٹھ تھاوُن کھڑا ژۄچہِ وَرٮ۪ن أکِس دۄن تیل پوٗنۍ دۄد اوم دۄد زامُت دۄد گٮ۪وٕ رَژھِ ہنا مَتھٕنۍ ماچھ رَژھِ ہنا مَتھٕنۍ پَتہٕ چھُ تھاوٕنۍ اکھ رَژھِ ہن یہِ تہِ چھُ 3 تھاوٕنۍ لٲنہِ لٲنہِ 3 تھاوٕنۍ اَتھ یُس زَن یہِ دٔچھُن کُن بُتھ کٔرِتھ درب چھِ أتھۍ پٮ۪ٹھ تھاوُن پیترَن ہُنٛد ناو ہٮ۪تھ ओम देवताभ्यः पितृभ्यश्च खोवरी योनि देवताभ्यः पितृभ्यश्च महायोगभ्यः वचनमा सुदासास् नित्यमेव भवन्तु तस्य प्रमाजतावसिते फाल्गुनमास कृष्णापकेशे महापरं कुजतं कुवारासनानितायः आत्मनवहं न पार्जता पाप हेवन महारानावहं पेतो पितामह पितामह याचतानो प्रपितामहनं या यतनं याचतां व्रतम सारनी पेत्रन हृ नावहं गژھِ پَرٕنۍ تھاوٕنۍ اکھ رَژھان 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 ژۄچہِ ہن پَکناوُن برٛونٛٹھ پَتہٕ 3 تھاوٕنۍ لٲنہِ प्रपितामहतनं याचतानो व्रत प्रपितामह व्रत प्रपितामह याचतानो माता माता यतनं याचतानो पितामही यतनं याचतानो प्रपितामही। प्रपितामहित्रं याचत हनव्रत प्रपितामहित्रं याचत माता महायतनं याचत न प्रमाता महायतनं याचत व्रत प्रमाता महायतनं याचत न माता महितनं याचत न प्रमाता महितनं याचत न व्रत प्रमाता महितनं याचत न समस्त महता मातृपक्षात जय पितृपक्षता गुरु शिशुबन्धनं ये कुलसमुद्भव ये प्रेता बहुमापन्ना ये च निषादवर्जिता अन्नदानेन ते सरलबन्ध समस्त वनमार्ग त्रयोदश 196 अत्र 8 2 ओम 2 क्या रचना यह मथिव सो त्रै अथि पे उमन च्वचन पे समस्त माता पितृभ्य द्वादश पितृभ्य अन्नम सदा स्वर्शयु दशवय अथ अन्नदीपनम निवारयथ लग नेट सत कोंग टेक रचना उमन च्वचन समस्त माता पितृभ्य यम जन दक्षिण साइड त्राव यमन पे लागन नेट सत टेक रचना मगर कोंग टेक समस्त माता पितृभ्य समाल बनम गंध सदा अथस्त्रय पारचना त्रवस अर्गहना पोषण पे नट किन यमन च्वचन पे समस्त माता पितृभ्य अर्घ सदा पुष्पम सदा मीनो अथस पे पारचना चिलम ची मज अर्घ फलन रटो अथ मन त्रयो दक्षिण अथ पे पारचना नट किन गि पोन त्रावन समस्त माता पितृभ्य दीप सदा धूप सदा समस्त माता अगर मुजहना अतन मेवा हना कैंसा सो थवन अतनसन उमन च्वचन पे रचना बे च्वच वरहना अख समस्त माता पितृभ्य बश बोज फल मूल बरन हराति अनम सदा त्रय तेल फलना माश रचना जो अथस मन त्रय उमन च्वचन पे रचना पान रचना त्रावन अथस पे युजन उमन च्वचन पे पे समस्त माता पितृभ्य चलो मद मिश्रम वद पात्र महाचमुनियम जलम सदा मीन वन दद रचन ओम दद माछ तेल सरशफ यह मेन चिलम मन पान रचन जबन सह गि पन खाली युत समस्त माता पितृभ्य हिम पानम सदा समस्त माता पितृभ्य क्षीर पान समस्त माता पितृभ्य मधुवन सम हिमम हिमम रन कार सद दक्षुण बे योन रटो अर्घ फलनाथ मत त्रय पान रचन वसंताय नमः ग्रीष्माय नमः वर्षभ्यो नमः शरदे नमः हेमंताय शिशिराय नमः षड्भ्यो नमः तुल च्वच रचना बे त्रयो अग्नस अग्नि सृष्टि कृते स्वाहा दशवय अथ सरशयो हस्तौ प्रक्षालय पवित्रान करियो नबर करियो प्राणायाम प्राणायाम कुर्यार्थ प्राणायाम कर मार बे लागुन पवित्र दिन नाव लावे अग्नस कुन रतम अमे युस कावल अतन ब्रोंठ कन अग्नस ब्रोंठ कन तह थोमुत तमे मन त्रालाव दिन रतम दासदना पाव मंचाम संतजना मंचाम सदा हता मंचाम यज्ञस्य अग्न यह जन अंद सो गोडनथ त्रमत सो दरबे 4 तजी इन 4 अंदन तो तम वटन त्रावनि अग्नस मज यज्ञस्य संततरस्य यज्ञस्य संततरण्या तुल पोषण त्रयो अग्नस धर्मं देहि धनं देहि पुत्र पौत्रांश देहि मे आयुरारोग्यमैश्वर्यं देहि मे हव्यवाहन भक्तिं देहि श्रियं देहि सुखं देहि स्वतंत्रनाथ देहभोगं च मोक्षं च मनोभिलेषितं तथा गच्छ गच्छ सुरा श्रेष्ठ ब्रह्म विष्णु महेश्वर यत्र देवल अथ यत्र देवलया सर्वे तत्र गच्छ हुता अग्न पानस कुन हो अग्नि पे अथ फिरनावन पानस कुन तेजोसि तेजमयी देहि यदा भगवान सन्निधासौ भगवान सन्निधासौ भगवान भगवान सन्निधासौ भगवान वन गई च्वच रचना बे तुलन यम जन हम 36 त्रयो तय अनकन उमन पे त्रयो च्वच रचना ब्याक त्रयो च्वच मिथना भगवान यखमा यतते अनम नमा त्रयो अथ पे पान रचना भगवान यखमा यतते आचमनियम नमा करियो दनवि नठो मज योन च्वच रचना रटो अथस मज तो त्रयो पानस कुन हो मगर अथ इन पे यम जन 36 त्रयो यमन 36 पे कन त्रावन हन तुमन शेब्या सनकादिवि नटकिन सनकादिविभ्यो अन्नम नमा त्रविस पान रचना तिथ पे आचमनि हम नमः अन्नयो महाराज चोट करियो चोटिस वन गोड थप रचन चोट युस जन थवन पत नबर कुन करियो अत चोटिस थपहन ओम या काचित् योगिनी रुद्रा सुम्या घोरतरा परा छेचरी भोचरी रहमा तुष्टा भवन्तु मे सदा लगु नट टेक रचना चटिस आकाश मातृभ्यो अन्नम नमः आकाश मातृभ्य लग स्मरा समालपनम गंधो नमः लघु नट टेक रचना आकाश मातृभ्य समान अथ त्रयो महारचना त्रयो मरा आकाश मातृभ्य अर्घो नमः पुष्पम नमः शाबाश त्रय तमारा वन बत रचना गोडनेथ स्वर्भ्या सर्भ्या यतन जन यम अनकन थमित यतन पेतरन सह बत थोव अतन त्रयतो बत दोद सब्जी वब्जी जन सब्जी आस कह सो रलवित मुजहना अत त्रावन यह बत रचना रचना त्रावन अतन महाराज ये जन यम अनकन थव पेतरन who नाव हेत यम च्वच थव अथि त्रावन रचना रचना। तर्भ्यः स्वर्गहिता पवित्रा पुनिराश्रय प्रतिग्रहणन्तु मे ग्रासं गावस्त्रैलोक्यमात् इन्द्र वर्ण वायव्या वायव्या नमिनर्दका वायुसा प्रतिग्रहन्तु इमं पिण्डं मयो ददं काकेभ्यो अनुमा शौनादि शौशल ववस्कुलोद्भव ताभ्यं पिण्डं प्रदास्यामि साधमिद सभ्यः सुना सभ्येन अपस करो खोबर यो हन बे त्रयम हल बे बद हन नष्किन इथे रावरवादिन स्नानं प्रतद्वाराणि वा अर्चनां याचमनम् अक्षयमानम् उपद त्रयम हल करो तो छुन बे यो त्रय बे बद हन इथे उमने अनकनन पे शनां च पतितानां च शब्दां पापरोगिणां वायसनां कृमीणां च शनकानिषद् देवः मनुषा पशुवयांसि सदाशर प्रेता पिशादा तर्वा समस्ता ये चान् मिच्छन्ति मया प्रदं पीपीलकाकिलपतङ्गाद बुभुक्षता कर्मणि बद्धवत् प्रयाति तेत्रार्थमिदं मयानं तेभ्यां श्रेष्ठं सुखिनो ये शां न माता न पिता न बन्धु नैवा सिद्ध्यर्थनमान् त्रितीर्थम् अन्नं भवेत् तम् एतद् यः तत्र पितं मुदिता भवन् मुदितः भवन्तः भूतानि सर्वं तथा तम् अन्नं यदि चारिष्णु ततो निदश तत्मादहं भूतनिकाय भूतम् अन्नं प्रयच्छामि भवत् चतुर्दश भूतगणो येष तत्र खलबोधसङ्ग तृप्त्यर्थम् अन्नं हि मया विशेषं तेषामिदं ते मुदिता इतिचार्य नरो दद्या अन्नं श्रद्धा सम भूवि भूतोपकाराय गृहे सर्वाशय करण बे खबर यो हंत्रावन बे बात हनि तब नरसिंह यमाय धर्मराजा मृत्युचांत का वह सदाकारा सर्वप्राण ओड औदम्बरा नीला ब्रदना परमेश्वर गोत्र भीमा चतुर्गुप्ता पाशा सकृता प्रेताधिपति नमः श्री यमा धर्मराजा चतुर्गुप्ता त्रप्तेराज करण बे दशरियो हन वह महारागो यु जन डुलजन तोय पन्ने रीति अनुसार यह कैंसा तुम त्रावन छो तो तह हेकु वन तुम त्रो यमन डुलजन तुम बतहन बत यह जन पन रीति तह कुलच रीति यह जन तुम पत पे आमद करान ती कर तो त्रावन डुलजन वुलजन डुलस वुलस ये पे तुम त्रावन ते त्रो तुम वन ये वैशभावना बोताय अनंत अनादि प्रेम बाढ़ त्रो तुम इन बैर वन तुम पन्ने रीति अनुसार अन इत्यादि। ओम ह्रीं श्री देवी पुत्र वटकनाथाय आगच्छ आगच्छ रक्ष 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 पूर्वे वटको वटकनाथ भैरवाय नमः। अहम अग्नि ओम ह्रीं श्रीं ओम ह्रीं ब्रैं भूतबलि भैरव आगच्छ आगच्छ अग्नि भूतबलिभ्यो नमः। दक्षिणे ओम ह्रीं श्रीं कपिल कपिल जटा जोट बार भासर अग्नि वेताल भैरव हे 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 दक्षिणे दक्षिणे अग्नि वेताल राजाय नमः। अनम नमः। नंदते ओम ह्रीं श्रीं बहुघातकीश्वर भैरव आगच्छ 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 नंदते बहुघातकीश्वराय नमः। पश्चिमे ओम ह्रीं ख्यां स्थान क्षेत्रपाल भैरव आयाहि आयाहि पश्चिमे स्थान क्षेत्रपालाय क्षेत्रपाल नमः। वायवे ओम ह्रीं श्रीं मां मंगलेश्वर भैरव आगच्छ आगच्छ वायवे मंगलराजाय नमः। अत्र ओम ह्रीं श्रीं ह स र च म ल व य नु योगिनि बलगण आगच्छ आगच्छ अत्र योगिनि बलिभ्यः नमः। ईशाने ओम ह्रीं श्रीं विषक्सेन भैरव आगच्छ आगच्छ ईशाने विषक्सेनाय नमः। वरदये ओम ह्रीं जयसेन भैरव रक्ष रक्ष हे हे वरदये जयसेन। पाताले ओम ह्रीं श्रीं तेज भैरव आगच्छ स्वाहा गजल पातले तेजाय नमः। ओम ह्रीं श्रीं चंड भैरव आगच्छ आगच्छ मध्ये चंडाय नमः। इथे पे सारने महाराज त्रावन पन्ने रीति अनुसार बतहन मकलो त्रवित पत गो हमन क्षेत्र पालन त्रावन अर्घ फलना ख्याम क्षेत्राज रामराशन सर्वा भैवरपद my पोषण पशु वन त्रित्र पोषण त्रय हमन अन कनन पे पोषण खोवरी योन गसान अन कनन पे पोष त्रावन आयु प्रजा धनां विद्यां स्वर्गमुख सखानि च प्रयच्छन्तु तथा राजं नृणां प्रीता पिता एष पिण्डो मया दत्तस्तव श्रीजनान् गययां पितृरूपेण स्वयम् एपोपगृहतम् आत्मना चार्थलाभाय क्षीमा विजयात् शत्रूणां भजनाशाय पितॄणां धरणात् पञ्चक्रोशं गया क्षेत्रं क्रोशमेकं गया यत्र तत्र स्मृत्यतं पितॄणां दत्तम् अक्षयम् तत्रामाख्या महावाहनं नैवदारटिमर पोषण पोषण रटिपे अस्मद्बलाभिद्बलबदाहवनमेव पूजनं पूजा न जानामि क्षम्यतां परमेश्वर। नमस्कारं करो नमस्कारं विरूपासना हवाशं सुना भवन्तु ईशान विष्णु कमल ऋतु विरूपासना विष्णु कमल करो अथान साफ। ترٛٲیِو کلشس پوشن ईशान विष्णु कमलासन कार्तिकेय वहनी त्रयार्क रजनीश गणेश क्रौंचामरेन्द्र कलशोद्भव कश्यपान पादम नमामि सततं पितृमुख कल कलश विमुक्त पूडित सिद्धि संग अमृचर महला बीजमानाप्सर पितृशतमपि बन्धुन् पुत्र पुत्रहनपि नर्कहद् आवाहनं नैव जानामि नैव जानामि पूजनं पूजा भागं न जानामि नमस्कारं करोमि परं पेज अहयामं क्षेत्र नमस्कारं करोमि नमः। अन्यु سا وۄنۍ ہُتٮ۪ن ہُہ کلش یُکُن کلش أنِو یُس زَن گَڑَس منٛز تھوٚمُت اوسوٕ تِم ڈوٗنۍ تِم أنِو پانَس برونٛٹھ کُن تہٕ دِیِو کلشہِ لَوِ ہَن سارنٕے اَمہِ منٛز دِیہُکھ ڈوٗنۍ ہَن وۄدٕ کلشم وۄپنیداس دِیُکھ لَوِ ہَنا وۄدٕ کلشم وۄپنیداس سۄژِنم وہاچتے پُرا واچنم وہاچتے پُرا وتِشھ برہمنسپتی دیوینتو توامہی وپپرینتو ماروتا سدان اِندرا پراشن بواسِتا ہریما دیو لَوِ ہَنا سارنٕے منترارتھا سُبرا پُرنا سنت منوتھا شتروٗنام پدنا شترو مِتॄणाم اُدیستوا آیُر آروگیم ایشوریم تم زیٖو شرداش تِم سارنٕے کلشہِ لَوِ ہَن دِنۍ اَمہِ گَڑٕ منٛز ڈوٗنۍ ہَن دِنۍ تہٕ کھیوٚن ڈوٗنۍ ہَن۔ تہٕ پَتہٕ گوٚو یہِ تُلُن اَتٮ۪ن یُس زَن یہِ بَتہٕ وَتہٕ چھُ اَتھ وَشہِ دیوُکھ پَشہِ دیوُکھ یُس تہِ تھوٚمُت چھُ یہِ گژھِ ترٛاوُن دٔریاوَس یِم پوش ووش یِم زَن أنٛدۍ أنٛدۍ آسان یہِ گژھِ اَتھ صاف کَرُن۔ پَتہٕ گوٚو پنٛنہِ کُلہِ ریٖتی اَنُسار کیٛاہ چھُو کَرُن تہٕ سُہ پَکناوُن برونٛٹھ کُن۔ ہرے اوم۔